गारुडशैलमध्ये कृपावशात्कल्पितसन्निधानं लक्ष्म्या समालिङ्गितवामभागं लक्ष्मीन्द्रसिंहं शरणं प्रपद्ये। सभायै नमः। एकादशदिवसीय अन्तर्जालीय तर्कसङ्ग्रहन्यायबोधिनी अपेक्षा अन्तिमदिने वयं स्मः। अस्मिन् दिनेऽपि अवशिष्टभागान् पाठयितुं समागताः सन्ति, अत्र विराजमानाः सन्ति गोपालजेशिकन्महाभागाः। तान् कलाशालापक्षतः स्वागतीकृत्य तेषां सौकर्यानुगुणम् अध्ययनपाठान् पाठयन्तु इति सम्प्रार्थ्य विरमामि। धन्यवादः। नमस्कारः आचार्यभ्यः, धन्यवादाः। ह्यः इदानीं ह्यः संस्कारलक्षणं पाठितं, तत्र दलप्रयोजनानि उक्तानि। इतः परं तत्र कश्चन विचारः आरब्धः, तं विचारम् इतः परं पश्यामः। तथा च अनुभवजन्या स्मृतिहेतुर्भावना इति भावनायाः लक्षणम् उक्तमस्ति, दलप्रयोजनान्यपि उक्तानि। इतः परम् अस्य लक्षणस्य विशिष्टबुद्धौ अतिव्याप्तिम् आशङ्कते पूर्वपक्षी, कथम् इति इदानीं प्रतिपादयति। ननु अत्र विशिष्टबुद्धिं प्रति विशेषणज्ञानस्य कारणता सकलतान्त्रिकमत्र सिद्धा। ते विशिष्टबुद्धिं प्रति विशेषणज्ञानं कारणम् इति सर्वैः तान्त्रिकैः अङ्गीक्रियते, बहुभिः अङ्गीक्रियते। अतः विशिष्टबुद्धिर्नाम का इत्यादिकं तु उदाहरणपूर्वकम् अग्रे एव ते प्रतिपादयन्ति। तथा च विशिष्टबुद्धिं प्रति विशेषणज्ञानं कारणम् इति कश्चन कार्यकारणभावः सर्वैः अङ्गीकृतः। यथा उदाहरणं प्रदर्शयति, यथा दण्डविशिष्टबुद्धिं प्रति दण्डज्ञानं कारणं। दण्डविशिष्टबुद्धिर्नाम दण्डप्रकारकज्ञानं। तथा च दण्डप्रकारकबुद्धित्वावच्छिन्नं प्रति दण्डज्ञानत्वेन कारणत्वम् इत्यापतितम्। दण्डप्रकारकबुद्धिः दण्डीपुरुषः इत्याकारकबुद्धिः, तत्र दण्डज्ञानं कारणम्। न हि दण्डम् अजानानः पुमान् दण्डीपुरुषः इति प्रत्येति। इत्युक्ते विशिष्टबुद्धिः उदाहरणरूपेण प्रदर्शयति, इदानीं दण्डीपुरुषः इति बुद्धिः अस्ति, दण्डीपुरुषः इत्युक्ते दण्डविशिष्टपुरुषः इति, दण्डीपुरुषो नाम दण्डविशिष्टपुरुषः इत्यर्थः। तर्हि दण्डविशिष्टपुरुषविषयकः विषयकं ज्ञानं भवति दण्डीपुरुषः इति ज्ञानम्। इदं ज्ञानं विशिष्टज्ञानं इत्युच्यते। तत्र दण्डविशिष्टपुरुषः इत्यत्र पुरुषः विशेष्यः, दण्डः विशेषणम्। तर्हि इदं विशिष्टज्ञानं इत्युच्यते, इदं ज्ञानं विशिष्टज्ञानम्। अस्य विशिष्टज्ञानस्य कारणं भवति विशेषणज्ञानं, कृते विशेषणमस्ति दण्डः। तर्हि दण्डज्ञानं दण्डविशिष्टपुरुषज्ञानं प्रति कारणम् इत्यर्थः लभ्यते। तत्र तत् किमर्थं तथा अङ्गीकर्तव्यम् इत्युक्ते दण्डज्ञानं दण्डविशिष्टपुरुषज्ञानं प्रति कारणम्। अन्यथा यः पुरुषः दण्डं न जानाति तर्हि तस्य पुरुषस्य अपि दण्डीपुरुषः इति ज्ञानं स्यात्, दण्डविशिष्टपुरुषज्ञानं स्यात्। यः पुरुषः दण्डमेव न जानाति तस्यापि दण्डीपुरुषः इति विशिष्टज्ञानं स्यात्। लोके तथा नास्ति किल, दण्डं यदा न जानाति तदा दण्डीपुरुषमपि न जानाति, विशिष्टबुद्धिरपि तस्य न भवति। तस्मात् किम् अवगम्यते इत्युक्ते दण्डविशिष्टपुरुषविषयकबुद्धिं प्रति आदौ दण्डज्ञानं, इत्युक्ते दण्डज्ञानं कारणं। तर्हि दण्डज्ञानमेव विशेषणज्ञानं, दण्डविशिष्टपुरुषज्ञानं विशिष्टज्ञानं, तर्हि विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति कार्यकारणभावः अवगम्यते। तथा च दण्डविशिष्टबुद्धिं प्रति दण्डज्ञानं कारणं। दण्डविशिष्टबुद्धिर्नाम का इत्युक्ते दण्डप्रकारकं ज्ञानं किल, दण्डः प्रकारः, विशेषणं यद्भवति स एव प्रकारः, ज्ञाने प्रकारः।
दण्डप्रकारक ज्ञानं तथा च दण्डप्रकारक बुद्धित्वावच्छिन्नं प्रति यत्र यस्यां बुद्धौ दण्डः प्रकारतया भासते तादृशबुद्धौ तादृशबुद्धिः नाम विशिष्टबुद्धिरेव भवति दण्डज्ञानत्वेन कारणं तादृशबुद्धिं प्रति दण्डज्ञानं कारणं दण्डज्ञानत्वेन कारणत्वम् इति आपतितम् इति आगच्छति दण्डप्रकारकबुद्धिः का इत्युक्ते दण्डीपुरुषः इत्याकारकबुद्धिः तर्हि दण्डीपुरुषः इति ज्ञानं बुद्धिः इति विशिष्टबुद्धिः यदि भवेत् तर्हि ततः पूर्वं दण्डज्ञानम् अपेक्षितं कार्यनीतपूर्ववर्ति किल कारणम् अतः दण्डज्ञानं पूर्वं भवेत् न हि दण्डम् अजानानः पुमान् दण्डीपुरुषः इति प्रत्येति किल दण्डं यः न जानाति सः तस्य दण्डीपुरुषः इति बुद्धिः कदापि न भवति तथा च एवञ्च यत्र अयं दण्डः इति प्रत्यक्षं जातं तदनन्तरं दण्डीपुरुषः इत्याकारकप्रत्यक्षम् उत्पन्नं तत्र दण्डीपुरुषः इत्याकारकप्रत्यक्षे अतिव्याप्तिः इदानीं दण्डीपुरुषः इति प्रत्यक्षे अतिव्याप्तिः कस्य इत्युक्ते भावनायाः लक्षण भावनालक्षणस्य दण्डीपुरुषः इति विशिष्टप्रत्यक्षे अतिव्याप्तिर्भवति इदं प्रत्यक्षं दण्डविषयकप्रत्यक्षम् आदौ दण्डः इति प्रत्यक्षं जातमिति उक्तं तर्हि दण्डप्रत्यक्षेण जातम् इदं प्रत्यक्षं नाम अनुभवः तर्हि अनुभवजन्यः अनुभवजन्यम् इदं ज्ञानं किल दण्डरूप दण्डप्रत्यक्षरूप दण्डप्रत्यक्षं नाम विशेषणप्रत्यक्षं किल विशेषणज्ञानं तर्हि विशेषणज्ञानजन्यं दण्डप्रत्यक्षरूप अनुभवजन्यं दण्डीपुरुषः इति प्रत्यक्षम् अपि च इदमेव प्रत्यक्षं भाविकाले दण्डीपुरुषः इति स्मरणं प्रत्यपि कारणं तर्हि अनुभवजन्यं स्मरणहेतु तर्हि अनुभवजन्यत्वे सति स्मरणहेतुत्वं दण्डीपुरुषः इति प्रत्यक्षे अस्ति इति कृत्वा तत्र अतिव्याप्तिः अनुभवजन्यत्वे सति स्मृतिहेतुत्वं तत्रापि अस्ति इति कृत्वा तत्र अतिव्याप्तिर्भवति तदेव उक्तम् एवञ्च यत्र अयं दण्डः इति प्रत्यक्षं जातं तदनन्तरं दण्डीपुरुषः इत्याकारकप्रत्यक्षम् उत्पन्नं तत्र दण्डीपुरुषः इत्याकारकप्रत्यक्षे अतिव्याप्तिः तद्धि स्वाव्यवहितपूर्वक्षणोत्पन्नदण्डज्ञानात्मक अनुभवजन्यं किल स्वाव्यवहितपूर्वक्षणक्षणे किं दण्डप्रत्यक्षं जातमस्ति किल तर्हि प्रत्यक्षं तु अनुभवः तर्हि अनुभवजन्यम् इदं दण्डज्ञानात्मक अनुभवजन्यम् जनिष्यमाणे इतः परम् अग्रे एतदनन्तरं किं भवति एतत् प्रत्यक् दण्डिप्रत्यक्षानन्तरं किं भवति स्मरणं कदाचित् कालान्तरे भवति जनिष्यमाणे दण्डीपुरुषः इत्याकारकस्मरणे कारणं च स्मरणं प्रति अनुभवः कारणं किल अतः इदम् अयम् अनुभवः दण्डीपुरुषः इति स्मरणं प्रत्यपि कारणं भवति अतः स्मृतिहेतुत्वमपि आगच्छति अतः स्मृतिं तदेव कारणं च स्मृतिं प्रति अनुभवस्य कारणत्वात् स्मृतिं प्रति अनुभवस्यापि कारणत्वमस्ति तथा च अनुभवजन्यत्वे सति स्मृतिहेतुत्वरूपभावनालक्षणस्य यथोक्तदण्डीपुरुषः इत्याकारक अनुभवे विद्यमानत्वात् अतिव्याप्तिः तथा च अनुभवजन्यत्वे स्मृतिहेतुत्वरूपं लक्षणं तत्र दण्डीपुरुषः इत्याकारक अनुभवे प्रत्यक्षे अस्ति इति कृत्वा तत्र अतिव्याप्तिः इति चेत् न चेत् तत्र इति एवं पूर्वपक्षे प्राप्ते तत्र उच्यते अत्र भ्रूमः अनुभवजन्यत्वम् अनुभवजन्यं जन्यत्वेषु स्मृतिहेतुत्वम् इत्यस्ति किल अनुभवजन्यत्वं नाम अनुभवनिष्ठकारणतानिरूपितकार्यताश्रयत्वं किल अनुभवेन जन्यम् इत्यस्ति तर्हि अनुभवः कारणं भवति तर्हि अनुभवे कारणता भवति अनुभवनिष्ठा कारणता तादृश जन्यत्वं नाम कार्यत्वं कार्यत्वं तु कारणतानिरूपितं भवति तर्हि अनुभवनिष्ठकारणतानिरूपितकार्यताश्रयत्वम् अनुभवजन्यत्वं किल अनुभवनिष्ठकारणतानिरूपितकार्यताश्रयत्वम् इति भवति तत्र कारणतायाम् अनुभवत्वावच्छिन्नत्वं निवेश्यते तर्हि इदानीम् अनुभवनिष्ठायां कारणतायाम् अनुभवत्वावच्छिन्नत्वं निवेश्यते तथा च किं भवति तथा च अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वम् अनुभवजन्यत्वम् इति लभ्यते अनुभवजन्यत्वं नाम अनुभवत्वावच्छिन्न अनुभवनिष्ठ इदानीं कारणतायाम् अनुभवत्वावच्छिन्नत्वं निवेश्यते इत्युक्ते इयं कारणता अनुभवत्वावच्छिन्ना भवेत् अनुभवे या कारणता वर्तते सा अनुभवत्वावच्छिन्ना भवेत् तर्हि अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वं
तदेव अनुभवत्व अनुभवजन्यत्वम् इत्यस्य अर्थः परिष्कृतः अर्थः तर्हि इदानीम् अतिव्याप्तिः नास्ति यतोहि इदानीं तद् वदति कथम् अतिव्याप्तिः नास्ति एवम् अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताशयत्वम् अनुभवजन्यत्वम् इति वदामश्चेत् कथम् अतिव्याप्तिः वार्यते इत्युक्ते तत् प्रतिपादयति तथा हि दण्डप्रकारकबुद्धित्वावच्छिन्नकार्यतानिरूपितदण्डज्ञाननिष्ठाया कारणता तस्यां न दण्डानुभवत्वम् अवच्छेदकम् दण्डानुभवात् दण्डस्मरणादपि दण्डप्रकारकबुद्धेरुत्पत्तेः अतः दण्डप्रकारकबुद्धित्वावच्छिन्नं प्रति अनुभवस्मरणसाधारणदण्डज्ञानत्वेनैव दण्डज्ञानस्य कारणतायाः स्वीकरणीयत्वेन दण्डज्ञानत्वस्यैव तदवच्छेदकत्वात् तथा च अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वस्य यथोक्तप्रत्यक्षानुभवे अभावात् नातिव्याप्तिः इदानीं किमस्ति इत्युक्ते दण्डप्रकार इदानीं किमस्ति अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वम् इति अनुभवजन्यत्वम् इति परिष्कृतं चेत् इदानीम् इदं कुत्र अस्ति इति पूर्वम् अनुभवजन्यत्वं कुत्र अस्ति इत्युक्तम् इत्युक्ते विशिष्टज्ञाने अस्ति इत्युक्तम् विशिष्टज्ञाने विशेषणज्ञानजन्यत्वमस्ति विशेषणज्ञानरूप अनुभवजन्यत्वमस्ति इत्युक्तं किल किन्तु इदानीं विशेषणज्ञानं विशिष्टज्ञानं प्रति कारणं तर्हि विशेषणज्ञाने अपि कारणता अस्ति तर्हि विशेषणज्ञाननिष्ठकारणतानिरूपितकार्यताश्रयत्वं विशिष्टज्ञाने अस्ति किन्तु विशेषणज्ञाननिष्ठाया कारणता अस्ति किल सा अनुभवत्वावच्छिन्ना न भवति इदानीं विशेषणज्ञानम् इत्यनेन दण्डज्ञानं स्वीक्रियते विशिष्टज्ञानं किमस्ति दण्डविशिष्टपुरुषविषयकं ज्ञानं दण्डप्रकारकज्ञानम् इत्युच्यते तर्हि दण्डप्रकारकज्ञानं प्रति दण्डज्ञानं कारणं तर्हि दण्डज्ञानं अनुभवत्वेन कारणं न भवति दण्डज्ञानत्वेनैव कारणं भवति कः अर्थः इत्युक्ते इत्युक्ते दण्ड इदानीम् अनुभवत्वेन कारणत्वम् इति वदामः विशेषणज्ञानस्य तर्हि किं भवति इत्युक्ते दण्ड अनुभवः यदा भवति तदानीमेव दण्डीपुरुषः इति प्रत्यक्षं भवेत् तथा नास्ति दण्डस्मरणमस्ति चेदपि अलं पूर्वं दण्डस्मरणमस्ति चेदपि किं भवति दण्डानुभवो वा भवतु दण्डस्मरणो वा भवतु दण्डं स्मरति तदानीमपि तदनन्तरमपि दण्डीपुरुषः इति ज्ञानं भवति अस्माकं किल यदा दण्डं स्मरति स्मृत्वापि अनन्तरं तादृशदण्डविशिष्टः अयं पुरुषः इति दण्डीपुरुषः इति ज्ञानं भवितुमर्हति विशिष्टज्ञानं भवितुमर्हति अतः केवलम् अनुभवेनैव तस्य ज्ञानं भवति इति नास्ति विशिष्टज्ञानं विशेषणज्ञानं सर्वदा अनुभवरूपमेव भवति चेदेव विशिष्टज्ञानं जनयति इति निर्बन्धः नास्ति विशेषणज्ञानमस्ति चेत् ज्ञानं तु अनुभवं वा अनुभवो वा भवतु स्मरणं वा भवतु तर्हि इदानीं विशेषणज्ञाननिष्ठायाः कारणतः सा ज्ञानत्वावच्छिन्ना न तु अनुभवत्वावच्छिन्ना किल इदानीं ज्ञानविशेषणज्ञानं स्मरणं वा भवतु अनुभवो वा भवतु तथापि विशिष्टज्ञानं भवति इति चेत् तर्हि तदीया कारणतः ज्ञानत्वावच्छिन्ना एव भवति अनुभवत्वावच्छिन्ना इति उच्यते चेत् तद् इदं किं भवति कारणतः अन्यून अनतिप्रसक्तधर्म एव किल कारणतावच्छेदकः भवति किल कारणतः न्यूनवृत्तिधर्मः अनुभवत्व कारणतः न्यूनवृत्तिधर्मः इत्युक्ते स्मरणे अपि कारणता अस्ति तत्र अनुभवत्वं नास्ति तर्हि अनुभवत्वं न अवच्छेदकं भवति कारणतायाः विशेषणज्ञाननिष्ठकारणतायाः अवच्छेदकम् अनुभवत्वं न भवति कुतः सः अन्यूनवृत्तिधर्मः कारणता अन्यूनवृत्तिधर्मः कारणता तत्रापि अस्ति स्मरणेपि अस्ति स्मरणमपि कारणं किल तर्हि कारणता स्मरणेपि अस्ति विशिष्ट विशेषणस्मरणेपि अस्ति तत्र अनुभवत्वं नास्ति तर्हि अनुभवत्वम् अनुभवत्वावच्छिन्ना कारणता इति वक्तुं न शक्यते स्मरणे अनुभवे साधारण अनुभवे च विद्यमानः यः धर्मः स एव ग्राह्यः स्मरणे अनुभवे च विद्यमानः धर्मः ज्ञानत्वं यदुभिः ज्ञानमेव किल अतः ज्ञानत्वं तर्हि ज्ञानत्वमेव कारणतावच्छेदकं भवति तर्हि तत्र विद्यमाना कारणता ज्ञानत्वावच्छिन्ना तर्हि अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वम् इति निवेशयामश्चेत् तर्हि विशिष्टबुद्धौ अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यता नास्ति इति कृत्वा तत्र अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वरूप अनुभवजन्यत्वविवक्षणे तत्र अतिव्याप्तिर्नास्ति इति अस्तु इदानीम् अत्र समन्वयः भवति वा इति चेत् प्रकृते तु समन्वयः भवति प्रकृते तु समन्वयः भवति संस्कारे समन्वयः कर्तव्यः संस्कारे तु अनुभवस्य अनुभवत्वेनैव कारणं
तर्हि अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यता कार्यताश्रयत्वं भावनासंस्कारे भावनाख्यसंस्कारे अस्ति किल संस्कारः संस्कारं प्रति अनुभवत्वेनैव कारणत्वं स्वीकृतम् अनुभव एव संस्कारं प्रति कारणं स्मरणं न अत्र ज्ञानत्वेन कारणत्वं न वक्तव्यं यतोहि स्मरणं न संस्कारं प्रति कारणम् अनुभव एव संस्कारं प्रति कारणं भवति तथा च अनुभवत्वावच्छिन्नकारणतानिरूपित इति संस्कारकारणता अनुभवे एव अस्ति अतः तत्र अनुभवत्वं कारणतावच्छेदकं भवति अतः अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वं संस्कारे आगच्छति इति कृत्वा तत्र समन्वयोऽपि भवति तदेव वदति तथा हि तथा च अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वस्य यथोक्तप्रत्यक्षानुभवे विशिष्टबुद्धिप्रत्यक्षे विशिष्टबुद्धिरूपप्रत्यक्षे विशिष्टप्रत्यक्ष इति दण्डी दण्डविशिष्टपुरुषविषयकप्रत्यक्षरूपविशिष्टबुद्धौ किमस्ति इत्युक्ते एतादृश अनुभवत्वावच्छिन्नकारणतानुरूपकार्यताश्रयत्वं नास्ति यथोक्तप्रत्यक्षानुभवे अभावात् अतः अतिव्याप्तिर्नास्ति नातिव्याप्तिः भावनायां तु लक्षणमिदं वर्तते तथा हि अनुभवेनैव भावनाख्यसंस्कार उत्पत्त्या भावनात्वावच्छिन्नं प्रति अनुभवत्वेनैव कारणताया कारणतया भावनात्वावच्छिन्नकार्यतानिरूपिता अनुभवनिष्ठाया कारणता तस्याम् अनुभवत्वम् अवच्छेदकं भवति मया उक्तं किल इत्युक्ते संस्कारसामान्यं प्रति किम् अनुभवः एव कारणं तर्हि कारणतावच्छेदकम् अनुभवत्वं भवति तर्हि भावनात्वावच्छिन्नकार्यतानिरूपितकारणतावच्छेदकम् अनुभवत्वम् अत्र भवति तर्हि अनुभवत्वावच्छिन्नकारणतावच्छेदकं भावनायाम् आगच्छति अतः अत्र असम्भवः नास्ति इति इत्युक्ते लक्षणसमन्वयोऽपि भवति इत्यर्थः अतः अनुभवत्वावच्छिन्नकारणतानुकार्यताश्रयत्वं भावनायां वर्तते इति अत्र असम्भवादिदोषः न भवति नन्वेवं स्मृतिहेतुत्वविशेषणवैयर्थ्यम् आपद्यते तर्हि द्वितीयं दलं किमर्थं स्मृतिहेतुत्वम् इति दलं व्यर्थं कुतः इत्युक्ते स्मृतिहेतुत्वं किमर्थं दत्तम् अनुभवजन्यत्वमात्रोक्तौ अनुभवध्वंसे अतिव्याप्तिः इति पूर्वं दलप्रयोजनवेलायां कथितम् अनुभवध्वंसे अतिव्याप्तिः किन्तु अनुभवध्वंसस्य या कारणता अस्ति अनुभवध्वंसं प्रति अनुभवस्य कारणत्वम् उक्तं किल तर्हि अनुभवध्वंसस्य कारणीभूतः यः अनुभवः तन्निष्ठा या कारणता सा अनुभवत्वावच्छिन्ना नास्ति सा अनुभवत्वावच्छिन्ना नास्ति तर्हि अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वं उक्तपरिष्कृतं रूपम् अनुभवध्वंसे नास्ति तत्र अतिव्याप्तिरेव नास्ति तर्हि स्मृतिहेतुत्वदलं किमर्थं तत्र अतिव्याप्तिर्भवति चेदेव किल तद्वारणासु स्मृतिहेतुत्वम् इति दलं दत्तं दातव्यं तत् किमर्थम् इति तत् कथम् इति इदानीम् उपपादयति नन्वेवं स्मृतिहेतुत्वविशेषणवैयर्थ्यम् आपद्यते तद्धि अनुभवध्वंसे अतिव्याप्तिवारणाय प्रागुपात्तं पूर्वमुक्तं तत्र अतिव्याप्तिवारणार्थं तद् दत्तम् इति न हि यथोक्त अनुभवजन्यत्ववक्षायाम् एतादृश अनुभवत्वावच्छिन्नकारणतानुकृतकार्यताश्रयत्वरूपम् अनुभवजन्यत्वम् इति विवक्ष्यते तदा अनुभवध्वंसे अतिव्याप्तिः न प्रसज्यते न हि इत्यस्ति किल न प्रसज्यते तथा हि कथं ध्वंसत्वावच्छिन्नं प्रति प्रतियोगिनः कारणत्वं प्रतियोगित्वेन रूपेण ध्वंसं प्रति ध्वंसं प्रति प्रतियोगिनः कारणत्वम् उच्यते किल तदेव किल प्रतियोगिविधा एव किल अनुभवस्य कारणत्वम् उक्तम् अनुभवध्वंसं प्रति अनुभवस्य ध्वंसं प्रति प्रतियोगिनः कारणत्वादिति इति रीत्यैव तत्र तस्य कारणत्वम् अङ्गीकृतं तर्हि ध्वंसत्वावच्छिन्नं प्रति प्रतियोगिनः कारणत्वं यत्र ध्वंसं प्रति प्रतियोगी कारणं भवति तत्र प्रतियोगित्वेन रूपेणैव तत् कारणं भवति न तु अनुभवत्वेन रूपेण अतः प्रतियोगित्वेन रूपेण कारणत्वं स्वीक्रियते अथवा तत्तद्ध्वंसत्वावच्छिन्नं प्रति तत्तद्ध्वंसं प्रति किं कारणं तत्तत् प्रतियोगिव्यक्तेः तद्व्यक्तित्वेनैव कारणं प्रतियोगिव्यक्तिः तद्व्यक्तित्वेन प्रतियोगिव्यक्तिः कारणं भवति अन्यथा इदानीं पश्यतु अनुभवत्वाव इत्युक्ते ध्वंस अनुभवध्वंसं प्रति अनुभवत्वावच्छिन्नं कारणम् इति तथा वक्तुं न शक्यते तर्हि यदा यदा अनुभवः भवति तदानीमपि तस्य ध्वंसः भवति तथा नास्ति इति किन्तु किं प्रतियोगित्वेन यदा अनुभवध्वंसः यदा भवति तदानीं सः अनुभवः प्रतियोगित्वेन तत् कारणं
प्रतियोगित्वेनैव तस्य कारणत्वम् अङ्गीक्रियते, अनुभवत्वेन न स्वीक्रियते. यद् अन्योनवृत्तिधर्मः, अनुभवत्वं तु मन्ये अन्यथावकं पूर्वम् अनुभवः अस्ति चेत् ध्वंसः भवति इति नास्ति. तत्र किमस्ति, इदम् अनुभवत्वं कारणतः अन्योनवृत्तिधर्मः भवति किल. ध्वंसः इदानीं घटपटादीनामपि ध्वंसः भवति किल, तत्रापि घटादीनां कारणत्वमस्ति, तत्र अनुभवत्वं नास्ति. अतः कारणतः अतिप्रसक्तधर्मः अन्योनवृत्तिधर्मः भवति अनुभवत्वम्. अतः अनुभवत्वम् आवश्यकं, किन्तु प्रतियोगित्वं प्रतियोगित्वं तत्र इदं भवति ध्वंसं प्रति प्रतियोगित्वं कारणतः आवश्यकम् इति वक्तुं शक्यते. सर्वत्र घटः अपि प्रतियोगि, घटध्वंसे घटस्य प्रतियोगित्वम् अस्ति इति अथवा तथा प्रतियोगित्वेन रूपेण तथा प्रतियोगित्वस्य अवच्छेदकत्वं वक्तुं न शक्यते. अतः तत्तद्ध्वंसं प्रति तत्तद्व्यक्तिः कारणं, तत्तद्ध्वंसं प्रति तत्तत् प्रतियोगिव्यक्तिः कारणम् इति स्वीक्रियते. तर्हि तत्रापि कारणतावच्छेदकं तत्तद्व्यक्तित्वमेव भवति. तर्हि अनुभवध्वंसं प्रति अनुभवस्य तत्तद्व्यक्तित्वेन कारणं, तत् अनुभवध्वंसं प्रति तदनुभवव्यक्तिः कारणं. तर्हि तद्व्यक्तित्वेनैव अनुभवव्यक्तेः कारणत्वं स्वीक्रियते. तर्हि कारणतावच्छेदकं तद्व्यक्तित्वमेव भवति, अनुभवत्वं न भवति. तथा च अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वम् अनुभवध्वंसे नास्ति इति. तथा च ध्वंसनिष्ठकार्यतानिरूपित एव ध्वंसत्वावच्छिन्नं प्रति प्रतियोगिनः कारणत्वं प्रतियोगित्वेन रूपेण, प्रतियोगित्वेन रूपेणैव तस्य कारणत्वं स्वीक्रियते. तत्र प्रतियोगित्वेन कारणत्वं स्वीक्रियते चेत् तदेव तदेव प्रतियोगित्वस्य सः अवच्छेदकत्वं न सम्भवति, कारणतावच्छेदकत्वं वक्तुं न शक्यते इति कृत्वा तत्र तत्तद्ध्वंसत्वावच्छिन्नं प्रति तत्तत् प्रतियोगिव्यक्तेः तत्तद्व्यक्तित्वेन कारणत्वं स्वीक्रियते. तथापि अनुभवत्वं कारणतावच्छेदकं न भवति इति अभिप्रायः. अतः कारणमित्येवं ध्वंसप्रतियोगिनोः कारण कार्यकारणभावः इति. यतोहि प्रतियोगित्वम् इति केवलान्वयीधर्मः, नित्यपदार्थेषु अपि तत् भवति. अतः प्रतियोगित्वेन रूपेण कारणत्वं वक्तुं न शक्यते. नित्यपदार्थानां ध्वंसः न भवति किल, अतः प्रतियोगित्वेन इति अनुक्त्वा तत्तद्व्यक्तित्वेन इति तत्तद्ध्वंसत्वावच्छिन्नं प्रति तत्तत् प्रतियोगिव्यक्तेः तत्तद्व्यक्तित्वेन कारणत्वम् इत्येवं रीत्या ध्वंसप्रतियोगिनोः कार्यकारणभावः. तथा च ध्वंसनिष्ठकार्यतानिरूपिताया अनुभवनिष्ठा कारणतः तस्यां प्रतियोगित्वम् अवच्छेदकम् अथवा तद्व्यक्तित्वं वा अवच्छेदकं भवति, न तु अनुभवत्वम् अपि. अतः अनुभवत्वं न भवति इति. तथा च अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वरूप अनुभवजन्यत्वविरहेणैव अतिव्याप्तिवारणसम्भवात् कृतं स्मृतिहेतुत्वविशेषणं. तर्हि स्मृतिहेतुत्वविशेषणेन इति चेत् तर्हि स्मृतिहेतुत्वविशेषणं व्यर्थम् इति चेत् न. स्मृतौ अतिव्याप्तिवारणमेव तद्विशेषणप्रवेशात् स्मृतिहेतुत्वं विवेशने अन्यथा किं भवति, स्मृतौ अतिव्याप्तिर्भवति, स्मरणे अतिव्याप्तिर्भवति. यतोहि स्मरणस्यापि अनुभवजन्यत्वम् अस्ति, तत्रापि अनुभवत्वावच्छिन्नजन्यत्वमेव अङ्गीक्रियते. अनुभवत्वावच्छिन्नकारणतानिरूपितकार्यताश्रयत्वमेव तत्रापि अस्ति इति अङ्गीक्रियते. तदेव तथा हि स्मृतिं प्रति अनुभव एव कारणं, स्मृतिं प्रत्यपि अनुभवः कारणं. मया ह्यः उक्तं किल, संस्कारद्वारा अनुभवोपि स्मृतिं प्रति कारणं भवति. यतोहि अनुभवं विना स्मृतिः नोत्पद्यते. यदि कस्यचित् अनुभवः एव नास्ति, कथं तस्य स्मरणं भवति? अतः पूर्वम् अनुभवः अपेक्षितः, अतः अनुभवः. किन्तु स्मृति अव्यवहितपूर्वकाले अनुभवः नास्ति चेदपि संस्कारद्वारा अनुभव स्मृति अव्यवहितपूर्ववृत्ति पूर्ववृत्तिः भवति अनुभवः व्यापारद्वारा इति उच्यते. अतः स्मृतिं प्रति अनुभव एव कारणं, न तु स्मृतिरपि. स्मृतिं प्रति स्मृतिः न कारणं, स्मृतिं प्रति अनुभव एव कारणम्. इदानीम् एका स्मृतिरागता, पुनः सा एव स्मृतिः पुनः कालान्तरेपि आगता चेदपि तादृशद्वितीयस्मृतिं प्रत्यपि अनुभव एव कारणं, न तु अत्र प्रथमस्मृतिः. अतः न स्मृतिः, न तु स्मृतिः. अतः घटस्मृतित्वावच्छिन्नं प्रति घट अनुभवस्य घटानुभवत्वेनैव कारणत्वम्. अतः घटविषयकस्मरणं किञ्चित् यावत् स्मरणं भवति तावत् स्मरणं प्रत्यपि घटानुभवत्वेनैव कारणत्वं स्वीकृतम् इति. अतः घटानुभवस्य घटानुभवत्वेनैव कारणत्वं, न तु घटज्ञानत्वेन. तत्र घटज्ञानत्वेन कारणत्वं न स्वीक्रियते. तत्र द्वितीयप्रथमघटस्मरणमपि तत्र कारणमिति नास्ति, अनुभवत्वेनैव कारणत्वं. लाघवात्
अन्यथा स्मृतेः अपि पुनः संस्कारान्तरं जायते इत्यादि कल्पनीयं भवति, बहु कल्पनीयं भवति। अतः लाघवात् घट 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 अनुभवत्वेनैव घटानुभवस्य घटस्मरणसामान्यं प्रति कारणत्वं स्वीक्रियते। तथा च घटस्मृतिनिष्ठकार्यदानिरूपिता घटानुभवनिष्ठा कारणता तस्यां घटानुभवत्वम् अवच्छेदकम्। तेन अनुभवत्वावच्छिन्नकारणदानिरूपितकार्यदार्शयत्वस्य स्मृतौ विद्यमानत्वात् तत्र अतिव्याप्तिः भवति। अतः स्मृतौ अतिव्याप्तिवारणार्थं स्मृतिहेतुत्वम् इति स्वीक्रियते। स्मरणस्य स्मरणं न कारणम्, इदानीम् उक्तं किल अनुभव एव कारणं स्मरणं प्रति, स्मरणस्य संस्कारः कारणं भवति, तदपेक्षया पुनः स्मरणं प्रति स्मरणान्तरं न कारणं भवति। अतः न स्मृतिः स्मृतिहेतुः, किल स्मरणं न स्मरणान्तरहेतुः भवति, अतः न तत्र अतिव्याप्तिः। अतः स्मृतिहेतुत्वनिवेशनेन स्मरणे अतिव्याप्तिः पाद्यते। इत्यलं पल्लवतल्लजकल्पानल्पजल्पनेन इति एतावता अलम्। इतोपि बहु अत्र परिष्कारादिकं कर्तव्यम्, अनेन तत्र सार्थक्यं सिद्धं भवति। एतावता अनन्तरं स्थितिस्थापकः इति अन्यथा कृतस्य पुनस्तादवस्थापादकः स्थितिस्थापकः स्वस्थापकः इति अस्ति। कठादिपृथिवी मातृवृत्तिः इति गुणः संस्कारः, तृतीयः संस्कारः। अनन्तरं कर्म उक्तमस्ति, चलनात्मकं कर्म इति तस्य लक्षणं। ततःपरम् ऊर्ध्वदेशसंयोगः उत्क्षेपणं, पञ्चकर्माणि किल, तद् उत्क्षेपणम् ऊर्ध्वदेशसंयोगहेतुः, अधोदेशसंयोगहेतुः अपक्षेपणं, शरीरसन्निकृष्टसंयोगहेतुः आकुञ्चनं, सन्निकृष्टम् इत्युक्ते इदं भवति किल अवयसङ्कोचः भवति तत्र, तत्र आकुञ्चनं, विप्रकृष्ट प्रसारणं, विप्रकृष्टसंयोगहेतुः प्रसारणं, विस्तृतं भवति किल तदा, अन्यत् सर्वं गगनं गमनम् इति। इतः परं सामान्यं नित्यम् एकम् अनेकानुगतं सामान्यं, परमपरं चेत् द्विधं सामान्यं, तत्र भेदः उक्तः, परन्तु अत्र लक्षणमुच्यते नित्यमेकम् अनेकानुगतं सामान्यम् इति। नित्यत्वे सति अनेकसमवेतत्वं सामान्यलक्षणम्, अनुगतं नित्यत्वे सति अनेकसमवेतत्वं सामान्यलक्षणं, सामान्यस्य लक्षणं। तत्र नित्यत्व अनुपादाने अनेकसमवेतत्वं संयोगे अपि अस्ति, संयोगात् द्विनिष्ठः किल, एकभिन्नः अनेकः, तर्हि संयोगः घटपटसंयोगः, घटेपि अस्ति पटेपि अस्ति, अनेकसमवेतत्वं संयोगे अपि अस्ति। अतः अति तत्र अतिव्याप्तिवारणार्थं नित्यत्वम् इति धर्मं, संयोगस्तु अनित्यः। अतः नित्यत्वे सति अनेकसमं सामान्य, नित्यत्व अनुपादाने संयोगादौ अतिव्याप्तिः, तत्रापि अनेकसमवेतत्वम् अस्ति। तद्वारणाय नित्यत्वविशेषणम् अतिव्याप्तिवारणाय अनेकसमवेतत्व अनुपादाने नित्यत्वमात्रोक्तौ आकाशादौ अतिव्याप्तिः, किल आकाशादौ नित्यत्वम् अस्ति इति कृत्वा तत्र आकाशादौ अतिव्याप्तिः, अतः तद्वारणाय अनेकसमवेतत्वम् इति विशेषणम्। अस्तु अनेकसमवेतत्वम् इति किमर्थं, नित्यत्वे सति समवेतत्वम् इत्येव भवतु, अनेकत्वम् इति किमर्थं, नित्यत्वे सति समवेतम् इति चेत् तत्र उच्यते आकाशे एवञ्च संयोगे च अतिव्याप्तिः न भवतः, किन्तु अनेकत्व अनुपादाने जलपरमाणुरूपादौ अतिव्याप्तिः, जलपरमाणुरूपं तत्तु नित्यम्, अपि च समवेतं भवति, जलपरमाणौ समवेतं भवति, गुणः किल, गुणस्तु द्रव्ये समवेत, रूपं तु गुणः, गुणस्तु द्रव्ये समवेतं भवति परमाणु, तर्हि नित्यत्वे सति समवेतत्वं जलपरमाणुरूपे अस्ति इति कृत्वा तत्र अतिव्याप्तिः भवति। अतः तद्वारा अनेकत्वम्, अनेकेषु समवेतं नास्ति, परमाणौ जलपरमाणौ एव तत् समवेतमस्ति, अनेकेषु न समवेतमस्ति इति कृत्वा तर्हि नित्यत्वे सति अनेकसमवेतं कुत्र अस्ति, सामान्यादिषु अस्ति, द्रव्यत्वादौ अस्ति किल, द्रव्यत्वं नित्यम्, अनेकेषु द्रव्येषु समवेतमस्ति इति, अतः अनेकेति। ततः परं सामान्यं परं सत्ता अपरं द्रव्यत्वादि इत्यादिकम् उक्तं। नित्यद्रव्यवृत्तयो व्यावर्तकाः विशेषाः इति, नित्यद्रव्यवृत्तयः नित्यद्रव्येषु वर्तमानः यः व्यावर्तकः सः विशेषः इति। नित्यद्रव्येषु परमाण्वादिषु वर्तमानाः, नित्यद्रव्येषु नाम परमाण्वादिषु, परमाण्वादिकमेव किल, कार्यरूप नित्या अनित्या च, नित्या कार्य परमाणुरूपा अनित्या कार्यरूपा इत्यस्ति किल, तत्र उक्तं किल पूर्वं, तत्र परमाण्वादयः परमाण्वादीनि नित्यद्रव्याणि, तत्र वर्तमानः विशेषः, तत्र विशेषः वर्तते, तत्र वर्तमानाः विशेषाच्च पदार्थाः। अत एव व्यावर्तकाः परमाणुषु वर्तमानत्वादेव किमस्ति, ते व्यावर्तकाः भवन्ति। व्यावर्तकाः नाम
इतर भेद अनुमापकाः इत्यर्थः व्यावृत्ति नाम किम् इतर भेद स्वस्मात् अन्यस्य भेदः भवति किल तदेव अत्र विवक्षते इतर भेदानुमापकः इतर भेदानुमिति कारणं भवति विशेषः इतर भेदानुमिति कारणं भवति अनुमापकः अनुमिति हेतु इतर भेदानुमिति हेतु पृथ्वी इतरेभ्यो भिद्यते इति आचार्यम् उक्तं किल पूर्वमपि व्यावर्तकं लक्षणं चेत् व्यावर्तकम् लक्षणे सिद्धे किं भवति इतरभेदानुमिति इदम् अन्यस्मात् भिन्नं स्वेतरस्मात् भिन्नम् इति अस्माकं ज्ञानं भवति किल तदेव नित्यद्रव्येषु परमाणुवासि वर्तमानात् एव व्यावर्तकाः इतरभेदानुमिति हेतुः नित्यद्रव्यवृत्तित्वरूपपक्षधर्मताप्रयोज्य इतरभेदानुमापकता शालिनः इत्यर्थः अत एव इति उक्तं किल अत एव व्यावर्तकाः इति नित्यद्रव्ये वर्तते नित्यद्रव्यवृत्तित्वात् किं लभ्यते इत्युक्ते पक्षधर्मत्वं लभ्यते पक्षधर्मताप्रयोज्य इतरभेद अनुमापकता किल अत्र नित्य तत्र नित्यद्रव्यं पक्षः भवति अनुमितिः किल अनुमितिः चेत् पक्षः भवति साध्यं भवति हेतुर्भवति तत्र विशेषः हेतुर्भवति इतरभेदः साध्यं भवति नित्यद्रव्यं तत्र पक्षः भवति पक्षे हेतुः भवति किल तदेव पक्षधर्मत्वं तर्हि नित्यद्रव्येषु विशेषः वर्तते इति वद कथनेन किं लभ्यते पक्षधर्मत्वं लभ्यते हेतुः पक्षे अस्ति इति ज्ञायते पक्षधर्मत्वमपेक्षितं किल हेतुः पक्षे अस्ति चेत् तर्हि तत्र किं भवति तदनन्तरम् अनुमितिः तत्र वक्तुं शक्यते इतरभेद अनुमितिः हेतुर्भवति तदानीमेव किल इतरभेद अनुमितिं प्रति इदं कारणं भवति किल पक्षधर्मत्वमपि पक्षधर्मताज्ञानम् अनुमितिं प्रति कारणम् अतः अनुमितिं प्रति इदं कारणं कदा भवति इदानीं पक्षधर्मत्वं पक्षे अस्ति इति कृत्वा इदमपि अनुमितिकारणम् इतरभेदानुमितिकारणं भवितुम् अर्हति तर्हि तत्र इतोपि परिष्कार तर्हि इदानीं लक्षणं कं किम् अस्ति इत्युक्ते नित्यद्रव्यनिष्ठविशेषतानिरूपित एकमात्रवृत्तिभेदानुमितिजनकतावच्छेदकप्रकारता प्रकारताश्रयत्वं विशेषाणां लक्षणम् तर्हि विशेषाणां लक्षणं किमस्ति इत्युक्ते नित्यद्रव्यवृत्ति द्रव्यनिष्ठविशेषतानिरूपित एकमात्रवृत्तिभेद अनुमितिजनकतावच्छेदकप्रकारताश्रयत्वम् अनुमितिजनकतावच्छेदकप्रकारताश्रयत्वम् इति इदानीं पश्यतु नित्यद्रव्यनिष्ठविशेषतानिरूपिता या इतरभेदानुमितिजनकतावच्छेदकप्रकारता तदाश्रय इतरभेदानुमितिं प्रति कारणं किम् इतरभेदविषयकपरामर्शः किल इतरभेदव्याप्य विशेषवान् परमाणुः नित्यद्रव्यं विशेषवत् नित्यद्रव्यम् इति किमस्ति इति परामर्शः इदम् अनुमितिजनकः इतरभेदानुमितिजनक अनुमितिं प्रति परामर्शकारणम् अत्र परामर्शः कः इति नित्यद्रव्यम् इतरभिन्नं स्वेतरभिन्नम् इति वक्तव्यं किल तर्हि नित्यद्रव्यं स्वेतरभिन्नम् इति तादृश इतरभेद विषयक अनुमितिः इतरभेद विधेयक अनुमितिः अनुमितिजनकः परामर्शः कः परामर्शः इत्युक्ते साध्यव्याप्यहेतुमान् पक्षः किल परामर्शः प्रकृते साध्यम् इतरभेदः इतरभेदव्याप्य विशेषवान् विशेषवत् नित्यद्रव्यम् इति परामर्शः तत्र परामर्शे नित्यद्रव्यं विशेषः तत्र विशेषः तत्र प्रकारः भवति तर्हि परामर्शकारणं चेत् तत्र परामर्शे या प्रकारता अस्ति विशेषे या प्रकारता अस्ति सा कारणतावच्छेदिका भवति अतः जनकतावच्छेदकप्रकारता इत्युक्ते विशेषनिष्ठा प्रकारता तादृश प्रकारताश्रयत्वं विशेषे अस्ति इति तत्र लक्षणसमन्वयः इति तत्र नित्यद्रव्यं नाम नित्यद्रव्यत्वेन न निवेशः क्रियते अत्र एवं स्वीक्रियते अनुमितिः एवं स्वीक्रियते एतत् परमाणुः तत्परमाणुभिन्नः विशेषात् इति स्वीक्रियते एतत् परमाणुः तत्परमाणुभिन्नः एतत् परमाण्वितरभिन्नः एतत् परमाण्वितरभिन्नः विशेषात् इति इति एव तत्र इदं स्वीक्रियते अनुमितिः स्वीक्रियते वस्तु एतत् परमाणुः अत्र प्रकृते इदमस्ति किम् अत्र किमस्ति नित्यद्रव्यम् अतः परमाणुः नित्यद्रव्यम् अतः एतत् परमाणुः एतत् परमाण्वितरभिन्नः
कुतः विशेषात् इति तत्र विशेषरूप हेतु तत्र स्वीक्रियते। तत्र पश्यतु अतः नित्यद्रव्यनिष्ठ अत्र परमाणुनिष्ठविशेषता निरूपित एकमात्रवृत्ति तदेव उक्तम् एकमात्रवृत्तिभेद अनुमितिजनता अवच्छेदम् इति एकमात्रवृत्ति यो भेदः तादृशभेद इदं भेदानुमितिः स्वीक्रियते एतत् परमाणुः अथवा एतत् परमाणुः तत्परमाणुभिन्नः इति स्वीक्रियते। तत्र उच्यते पार्थिवपरमाणु जलादिभेदानुमापकगन्धे अतिव्याप्तिवारणाय एकमात्रवृत्तित्वम् अन्यथा इदानीम् एकमात्रवृत्तित्वम् इति निवेश्यते तर्हि किं भवति पार्थिवपरमाणुः जलादि भिन्नः इति अनुमितिः। तत्र हेतुरस्ति गन्धात् किल पार्थिवपरमाणु जलादिभेदः अस्ति भेदानुमितिः भवितुमर्हति कथं गन्धरूपहेतुना वक्तुं शक्यते। तर्हि गन्धः पार्थिवपरमाणुः एव किल भवति जलादो न भवति किल तर्हि पार्थिवपरमाणुः किमस्ति जलादिभिन्नः इति अनुमितिः भवितुमर्हति गन्धात् इति हेतुना। तर्हि तादृश अनुमितिः जनकतावच्छेदकप्रकारताश्रयितं नित्यद्रव्यविशेषक अनुमितिः जनकतावच्छे भेदानुमितिः केवलं भेदानुमितिः इदानीं जलभेदः स्वीकृतः जलादिभेदः स्वीकृतः तर्हि भेदानुमितिः जनकतावच्छेदकप्रकारताश्रयत्वं किं गन्धेऽप्यस्ति इति कृत्वा तत्र गन्धे अतिव्याप्तिर्भवति अतः तद्वारणार्थम् एकमात्रवृत्ति वृत्तित्वं भेदविशेषणम् एकमात्रवृत्ति इति। तर्हि एकमात्रवृत्तिभेदः नास्ति इत्युक्ते मया तदेव तदेव उक्तम् एतत् परमाणुः एतत् परमान्वितर भिन्नः इति चेत् अयम् इतरभेदः कुत्र भवति एतत् परमाणुः एव भवति एकमात्रवृत्तिभेदः। इदानीं जलादिभेदः यदि वदामः जलादिभेदः घटादोपि अस्ति किल जलादिभिन्नः एतत् परमाणुः जलादिभिन्नः गन्धात् इत्यपि वक्तुं शक्यते। तर्हि जलादिभेदः केवलम् एतत् परमाणुः नास्ति अन्यत्रापि अस्ति घटादोपि अस्ति इति कृत्वा एकमात्रवृत्तिभेदः अपेक्षितः। यः इतरभेदः स्वीक्रियते सः एकस्मिन्नेव वस्तुनि भवेत्। इदानीम् एतत् परमाणुः एतत् परमान्वितरभिन्नः इति वदामश्चेत् तत्र एतत् परमान्वितरभेदः कुत्र भवति केवलम् एतत् परमाणुः एव भवति इति कृत्वा तत्र समन्वयः भवति एकमात्रवृत्तिभेद अनुमिति जनकतावच्छेदकप्रकारताश्रयत्वं विशेषः अस्ति तत्समन्वयः। गन्धे तु एकमात्रवृत्तिभेदः नास्ति सः भेदः घटादिवृत्त्यस्ति इति कृत्वा तत्र अतिव्याप्तिः वार्यते एकमात्रवृत्तिदलेन। अनन्तरं नित्यद्रव्यनिष्ठविशेषता इत्यस्ति तत् किमर्थम् उक्तम् इति चेत् घटादौ तदितरभेदानुमापके तद्रूपादौ अतिव्याप्तिवारणाय निरूपितान्तम्। इदानीं किमस्ति तद्घटः स्वेतरभिन्नः तद्घटेतरभिन्नः तद्रूपात् इति प्रयोगः। इदानीं तद्घटेतरभेदः अस्ति तर्हि एकमात्र वृत्तिभेदः अस्ति तादृश अनुमितिः भवति तद्रूपात् इति हेतुना अनुमातुं शक्यते किल तद्रूपं कुत्र भवति तद्घटे एव भवति तद्घटरूपं कुत्र भवति तद्घटे एव भवति अतः अयं तद्घटः तद्घटः सः घटः इत्युक्ते तद्रूपं यत्र अस्ति सः घटः स्वेतर भिन्नः इति अनुमितिः भवितुमर्हति तद्रूपं तत्रैव किल अस्ति अतः तेन अनुमातुं शक्यते तर्हि तत्र अतिव्याप्तिर्भवति किल एकमात्रनिष्ठभेदानुमा अनुमितिजनकतावच्छेदकप्रकारताश्रयत्वं तद्रूपे अस्ति। अतः किं कृतं नित्यद्रव्यनिष्ठविशेषता निरूपिता प्रकारता इति वक्तुं तर्हि नित्यद्रव्यं घटः न नित्यद्रव्यम् इति कृत्वा तत्र नित्यद्रव्यं किं भवति इत्युक्ते परमाणुवादिकमेव भवति तर्हि तत् एतत् परमाणुः तदेव स्वी परमाणुव्यक्तिः स्वीकर्तव्या तदेव नित्यद्रव्यं भवति एवम् आकाशादिकमपि भवति नित्यद्रव्यम् इदं तु न भवति घटादिकं तु न भवति इति कृत्वा तत्र दोषः वार्यते। किं घटादौ नित्यद्रव्यनिष्ठविशेषता नास्ति किल घटादिनिष्ठाया विशेषता सा नित्यद्रव्यत्वावच्छिन्ना किन्तु इदमेव भवति किं घट अनित्यद्रव्यनिष्ठा विशेषता सा इति कृत्वा तेन वार्यते घटादौ तदितरभेदानुमापके तद्रूपादौ अतिव्याप्तिवारणाय निरूपितान्तं
नित्यद्रव्यनिष्ठ विशेषता निरूपितत्वं प्रकारतायां निविष्टं तद् तदर्थमिति इतः परं एतेन व्यावर्तकाः इत्यस्य नित्यद्रव्य विशेषके इतरभेदानमिति प्रयोजकाः इत्यर्थकतया लक्षणपरत्वेन साफल्येऽपि नित्यद्रव्यवृत्तेः इति विफलमेव स्वरूपाख्यानस्यापि कृतत्वादिति प्रत्युक्तम् केचन वदन्ति नित्यद्रव्यव्यावर्तकाः विशेषाः इति वक्तुं शक्यते किल नित्यद्रव्यव्यावर्तकाः विशेषाः नित्यद्रव्यवृत्तयः इति किमर्थम् उक्तम् इति चेत् तत्र कारणमुक्तं पूर्वं किमुक्तं नित्यद्रव्ये पक्षधर्मत्वं सम्पादयितुं नित्यद्रव्यवृत्तित्वं तत्र वक्तव्यं न पक्षधर्म तेन पक्षधर्मता सिद्ध्यति पक्षधर्मतायाः व्यावर्तकता प्रयोजकत्वं सम्पादनार्थं तत् इति पूर्वमुक्तं किल तत्र नित्यद्रव्यवृत्तित्वं विशेषे ज्ञाते सति विशेषस्य इतरभेद अनुमापकत्वं रूपं व्यावर्तकत्वं सिद्ध्यति तर्हि व्यावर्तकता प्रयोजिका भवति नित्यद्रव्यवृत्तित्वं वृत्तिता अतः नित्यद्रव्यवृत्तिविशेषाः इति विशेषाः इति वृत्तयः विशेषाः इति तैः उक्तं केचन किं वदन्ति नित्यद्रव्यवृत्तिपदं किमर्थम् इति शङ्कां कृत्वा तत् केवलं स्वरूपकथनम् इति व्याख्यानं कुर्वन्ति तत् केवलं स्वरूप इत्युक्ते व्यावर्तकः इति कथनेनैव नित्यद्रव्यवृत्तित्वम् आगच्छति नित्यद्रव्यव्यावर्तकः विशेषः इति कथनेनैव तत्र इदम् लक्षणकथनेनैव इदं प्राप्तं नित्यद्रव्यवृत्तित्वं प्राप्तं विशेषे किल यतोहि व्यावर्तकाः इत्यस्यैव नित्यद्रव्यविशेषके इतरभेदान्मिति प्रयोजकाः इत्यर्थः लभ्यते तेनैव तदेव लक्षणम् इति उच्यते चेत् तर्हि नित्यद्रव्येषु वर्तते विशेषाः इति किमर्थं वर्तन्ते विशेषाः इति किमर्थं वक्तव्यम् अपेक्षा एव न व्यावर्तकम् इति वदामश्चेदेव अवगम्यते तत् लक्षणसम विशेषे लक्षणसमयः भवति तर्हि नित्यद्रव्यवृत्तित्वमिति अधिकं किमर्थम् उक्तम् नित्यद्रव्यवृत्तयो विशेषास्तु अनन्ता एव इति पूर्वमपि उक्तम् इति चेत् किमर्थं तद् इति चेत् तत्र समाधानं वदन्ति एवं सत्यम् इदं लक्षणं लभ्यते अनेनैव लक्षणेन लक्षणवाक्येनैव इदं पर्याप्तं व्यावर्तकत्वं नित्यद्रव्यव्यावर्तकत्वम् इति वदामश्चेदेव विशेषस्य लक्षणं परिवसनं भवति तत् केवलं स्वरूपकथनं विशेषश्चेत् नित्यद्रव्येषु वर्तते इति कथनार्थम् उक्तम् इति तैः अन्यैः व्याख्यानं कृतं तथा तत् न एतेन प्रत्युक्तं तथा नास्ति अस्माभिः एवं परिष्कारः कर्तव्यः तर्हि तदर्थं नित्यद्रव्यवृत्तित्वं ज्ञायते चेदेव पक्षधर्मत्वं लभ्यते पक्षधर्मत्वं लभ्यते चेदेव अनुमिति प्रयोजकत्वम् अत्र उपादितुं व्यावर्तकत्वम् अनुमितिप्रयोजकत्वरूपम् इतरभेदानुमितिप्रयोजकत्वरूपं व्यावर्तकत्वम् उपादितुं शक्यते इति तद् आवश्यकमेव स्वरूपकथनं न इति इतः परं अनन्तरं समवायः नित्यसम्बन्धसमवायः इति तत्रापि दलप्रयोजनं वक्तव्यं नित्यत्वे सम्बन्धत्वम् इति केवलं सम्बन्धत्वमात्रोक्तौ संयोगादौ अतिव्याप्तिः अथवा नित्यत्वं नित्यत्वमात्रोक्तौ आकाशादौ अतिव्याप्तिः अथवा नित्यत्वे सम्बन्धत्वम् अनन्तरम् इदमुक्तम् अयुतसिद्धवृत्तिः समवायः इति अयुतसिद्ध सिद्धपदार्थे वर्तते अयं सम्बन्धः इति अयुतसिद्धत्वं नाम किम् इति शङ्कायाम् ययोर्मध्ये एकम् अविनश्यदवस्थम् अपराश्रितमेवावतिष्ठते एकम् अविनश्यदवस्थम् विनाशात् प्राक्कालपर्यन्तं विनाशात् प्राक्कालपर्यन्तम् अन्यम् आश्रित्यैव तिष्ठति यत् तयोः एकम् अविनश्यदवस्थम् अपरा आश्रितमेव भवति तर्हि तयोः पदार्थयोः अयुतसिद्धत्वं स्वीक्रियते तयोः समवायसम्बन्धः भवति इदानीं रूपं तस्य नाशपर्यन्तं कुत्र भवति तत्रैव भवति इति अर्थः इत्युक्ते अपराश्रितमेव द्रव्यम् आश्रित्यैव तिष्ठति इति कृत्वा रूपद्रव्ययोः इदमस्ति समवायसम्बन्धः भवति इति एवम् अवयवावेनो गुणगुणिनो क्रियाक्रियावन्तो जातिव्यक्ति विशेषनित्यद्रव्ये च इत्युक्तं किन्तु नित्यपदार्थाः अपि नित्यपदार्थानामपि समवायसम्बन्धः अस्ति अविनश्यदवस्थम् इति वक्तुं न शक्यते इति चेत् तत्र अत्र उच्यते यन्निष्ठकालनिरूपित आधेयता सामान्यं यदवच्छिन्नं तदुभय अन्यतरत्वम् अयुतसिद्धत्वम् इत्यर्थः उच्यते यावत्कालपर्यन्तं यत् यत् एक यत्र तिष्ठति सर्वदा एकत्रैव यदि तिष्ठति तयोः अयुतसिद्धत्वम् इत्युच्यते यत् यः पदार्थः सर्वेषु अपि कालेषु तत्रैव भवति चेत् तर्हि तयोः पदार्थयोः यत्र भवति तयोः पदार्थयोः अयुतसिद्धत्वम्
इत्युच्यते। पश्यन्तु सर्वोऽपि पदार्थः काले भवति किल, काले यदवच्छेदेन भवति इति दृष्टम्। यन्निष्ठकालनिरूपित आधेयता सामान्यं स्ववृत्तिता सामान्यं यावत्कालपर्यन्तम् अत्र काले वर्तते तावत्कालपर्यन्तं कुत्र भवति, यदवच्छेदेन भवति, तर्हि तद् अवच्छेदक तद् यदवच्छेदेन तद्भवति। तयोर्मध्ये तद् अवच्छेदक तत्र वृत्तिमत्पदयो पदार्थयोः ऐकसिद्धत्वम् इति अङ्गीक्रियते। इदानीं पश्यतु रूपमस्ति किल, रूपं घटे इति रूपं काले अस्ति, यावत्कालपर्यन्तं रूपं वर्तते तावत्कालपर्यन्तं तत् कुत्र भवति, घटे एव, इत्युक्ते घटे नाम द्रव्ये एव, द्रव्याश्रितमेव भवति किल। तदेव उक्तं यन्निष्ठकालनिरूपित आधेयता सामान्यं, काले रूपमस्ति, यन् यत् यत् शब्देन रूपं स्वीक्रियते, अथवा इदानीं कपालघटयोः पश्यामः, यावत्कालपर्यन्तं घटः तिष्ठति तावत्कालपर्यन्तं घटः कपाले एव तिष्ठति। तर्हि तदेव पश्यतु यन्निष्ठ घटनिष्ठ कालनिरूपित आधेयता सामान्यं, घटः यावत्कालपर्यन्तं तिष्ठति इत्युक्तं किल, तर्हि काले घटः अस्ति, तर्हि घटनिष्ठा आधेयता किल, घटः आधेयः कालम् अधिकरणं, तर्हि घटनिष्ठ यन्निष्ठकाल घटनिष्ठकालनिरूपिता आधेयता, आधेयता सामान्यं सर्वदा, काले घटः यदा यदा ज्ञायते तदेव यावत्कालपर्यन्तम् इत्यर्थः, यावत्कालपर्यन्तं घटः तावत्कालपर्यन्तं यदवच्छेदेन भवति कपालावच्छेदेन किल, यदा यदा घटं पश्यति तदा सर्वदा तद् कपाले एव तिष्ठति इति कृत्वा घटकपालयोः समवायः सम्बन्धः, तयोः ऐतसिद्धत्वम्, तयोः ऐतसिद्धम् इति। जातिस्थले अपि तथैव, इदानीं नित्यपदार्थेषु अपि तथैव, जातिव्यक्त्योः पश्यतु द्रव्यत्वं यावत्कालपर्यन्तं तिष्ठति तावत्कालपर्यन्तं द्रव्यमाश्रित्येव तिष्ठति किल। तर्हि काले द्रव्यत्वनिष्ठा या आधेयता, कालनिरूपिता या आधेयता, सा द्रव्यत्वा द्रव्यावच्छिन्ना भवति, द्रव्यावच्छेदेनैव द्रव्यत्वं तत् सर्वेषु कालेषु प्रदीयते किल, अस्माकं तथैव किल, यदा द्रव्यत्वं प्रतीयते सर्वदा किं भवति, द्रव्याश्रितमेव प्रतीयते इति न वर्तते, द्रव्यत्वं यावत्कालपर्यन्तं तिष्ठति तावत्कालपर्यन्तं द्रव्ये एव तिष्ठति, अतः तयोः ऐतसिद्धत्वम् इति कृत्वा तत्र समवायसम्बन्धः भवति। अनन्तरम् अवयवाविनोः गुणगुणिनो अनन्तरं क्रियाक्रियावन्तो जातिव्यक्तिविशेषनित्यद्रव्ये च इति तत्र इदानीम् उक्तवान्। अनादिस्तान्तः प्रादुर्भावः, इतः परम् अभावः, अनादिस्तान्तः प्राग्भावः, अनादिः नाम प्राग्भाव अप्रतियोगित्वं, प्राग्भाव अप्रतियोगित्वे सति शान्तः अन्तवत्त्वं नाम ध्वंसप्रतियोगित्वं, प्राग्भाव अप्रतियोगित्वे सति ध्वंसप्रतियोगित्वं प्राग्भावस्य लक्षणं, प्राग्भावस्य प्राग्भावो नास्ति ध्वंसः अस्ति, अतः प्राग्भाव अप्रतियोगित्वं तत्र अस्ति, ध्वंसप्रतियोगित्वम् अपि अस्ति, तस्य ध्वंसः अस्ति इति कृत्वा ध्वंसप्रतियोगित्वमपि अस्ति। सादिरणन्तः उत्पत्तेः पूर्वं कार्यस्य इति, सादिरणन्तः प्रध्वंसाभावः, यस्य तावत् प्राग्भावः भवति ध्वंसः नास्ति, नाशस्य प्राग्भावः इदानीम् उत्पन्नः, इदानीं नष्टः इति उच्यते किल, इदानीं तस्य उत्पत्तिर्भवति किन्तु तस्य नाशस्य नाशः न भवति, प्राग्भावस्य उत्पत्तिर्न भवति नाशः भवति, ध्वंसस्य उत्पत्तिर्भवति नाशः न भवति, अतः प्राग्भावप्रतियोगित्वे सति ध्वंस अप्रतियोगित्वम् इति प्रध्वंसाभावस्य लक्षणम्। अनन्तरम् उत्पत्तेरनन्तरं कार्यस्य किल, कार्योत्पत्ति अनन्तरं कार्यस्य नाशः भवति किल, यः ध्वंसः सः ध्वंसः, अभावः यः अभावः अस्ति सः ध्वंसः इत्युच्यते। त्रैकालिकः संसर्गाभावः अत्यन्ताभावः इति, नित्याभावः यः अभावः नित्यः सः अत्यन्ताभावः इत्युच्यते। तदेव उच्यते प्राग्भावप्रतियो अप्रतियोगित्वे सति ध्वंस अप्रतियोगित्वे सति अन्योन्याभावभिन्नत्वे सति अत्यन्ता इति अभावत्वम् अत्यन्ताभावस्य लक्षणं। तर्हि अत्यन्ताभावो नाम कः, प्राग्भाव अप्रतियोगित्वे सति किल, प्राग्भावप्रतियोगी अभावः इदं ध्वंसः प्रध्वंसाभावः, अतः प्राग्भाव अप्रतियोगित्वे सति एवं ध्वंस अप्रतियोगित्वे सति किल, प्रध्वंस इत्युक्ते नित्यत्वं नाम तदेव, प्राग्भाव अप्रतियोगित्वे सति ध्वंस अप्रतियोगित्वं, यस्य उत्पत्तिरपि नास्ति नाशोपि नास्ति स एव नित्यः किल, तर्हि प्राग्भावस्य प्रतियोगी न भवति ध्वंसस्य प्रतियोगी न भवति, अतः प्राग्भाव अप्रतियोगित्वे सति ध्वंस अप्रतियोगित्वे सति ध्वंस अप्रतियोगित्वं नित्यत्वं, तर्हि तदेव दलद्वयमस्तं, प्राग्भाव अप्रतियोगित्वे सति ध्वंसः प्रतियोगित्वे सति अन्योन्याभावः, अन्योन्याभावोपि नित्यः,
अतः अन्योन्याभाव भिन्नत्वं भिन्नः यः अभावः सः संसर्गभावः अतः अन्योन्याभाव भिन्न भिन्नत्वे सति अभावत्वम् अत्यन्ताभावस्य लक्षणम् इदानीं ध्वंस प्राग्भाव अप्रतिवर्तित्वं न निवेशते चेत् ध्वंस इति व्याप्ति अतः तत्र प्राग्भाव अप्रतियोगित्वम् इत्युक्तं प्राग्भाव ध्वंस प्राग्भाव अन्योन्याभाव आकाशादीनां वारणा यथाक्रमं पश्यतु ध्वंस ध्वंसे वारणार्थं प्राग्भाव अप्रतियोगित्वम् एवं तस्य ध्वंस अप्रतियोगित्वमस्ति इति अनन्तरम् अन्यसर्वमस्ति प्राग्भावे प्राग्भाव अप्रतियोगित्वमस्ति किन्तु ध्वंस अप्रतियोगित्वं नास्ति इति कृत्वा तत्र प्राग्भावे अतिव्याप्तिवारणार्थं ध्वंस अप्रतियोगित्वं दलं द्वितीयदलं तृतीयम् अन्योन्याभावे अति प्राग्भाव अप्रतियोगितस्य ध्वंस अप्रतियोगितस्य अभावत्वम् अन्योन्याभावे अस्ति इति कृत्वा तत्र अतिव्याप्ति अतः अन्योन्याभाव भिन्नत्वम् इति यथाक्रमं विशेषणोपादनम् अनन्तरम् आकाशादीनाम् अभावत्वं चतुर्थं विशेषदलं नास्ति अभावत्वं नास्ति चेत् प्राग्भाव अप्रतियोगितस्य ध्वंस अप्रतियोगित्वं नित्यत्वम् आकाशे अस्ति आकाश अन्योन्याभावः भिन्नः भवति इति कृत्वा तत्र अतिव्याप्तिर्भवति आकाशे अतः अभावत्वम् इति निर्दिष्टं वस्तुतस्तु संसर्गाभावत्वम् अत्र त्रैकालिकसंसर्गाभावः अत्यन्ताभावः इत्युक्तं किल संसर्गाभावत्वं नाम तादात्म्यभिन्नसम्बन्धावच्छिन्नं प्रतियोगिताः अभावत्वं सम्बन्धावच्छिन्न प्रतियोगिताः अभावत्वम् इति लघुलक्षणमिदं तादात्म्यसम्बन्धभिन्नसम्बन्धावच्छिन्न प्रतियोगिताः अभावत्वं तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताः अभावत्वम् अन्योन्याभावत्वं किल अन्योन्याभावस्थले एव किल तादात्म्यसम्बन्धेन इदं न भवति इति उच्यते अतः तत्र प्रतियोगिता तादात्म्यसम्बन्धावच्छिन्ना भवति तद्भिन्न भिन्नः यः यः सम्बन्धः संयोगसम्बन्धः समवायसम्बन्धः इत्यादि यः कोऽपि सम्बन्धः भवतु तादृशसम्बन्धावच्छिन्न प्रतियोगिताः अभावत्वम् अत्यन्ताभावत्वं तादृश अभावत्वम् अत्यन्ताभावे एव भवति ध्वंसप्राग्भावयोः संसर्गावच्छिन्न प्रतियोगिताकत्वं न स्वीक्रियते ध्वंसः एतत् सम्बन्धः इत्युक्ते संयोगसम्बन्धावच्छिन्न प्राग्भावः प्रतियोगिता प्राग्भावः इति इत्यादिकं न स्वीक्रियते ध्वंसप्राग्भावयोः किञ्चित् सम्बन्धावच्छिन्न प्रतियोगिताकत्वं न स्वीक्रियते इति कृत्वा सम्बन्धावच्छिन्न प्रतियोगिताकत्वदलेनैव तत्र वारणं भवति अन्योन्याभावे अतिव्याप्तिवारणार्थं तादात्म्यसम्बन्धभिन्नसम्बन्धावच्छिन्न प्रतियोगिताकत्वम् इति लक्षणनिवेशनं तेनैव द्वारा त्रैकालिके इति स्वरूपाख्यानम् एव इति वदति तर्हि त्रैकालिकः संसर्गाभावः संसर्गाभावः इति कथनेनैव अलं तादात्म्यसम्बन्धभिन्नसम्बन्धावच्छिन्न प्रतियोगिताकाभावः इति कथनेनैव अलं तैकालिकः इति किमर्थम् उक्तं स्वरूपकथा नित्यः भवति वस्तुतः सा नित्यः भवति तादात्म्येति अनन्तरम् अन्तिमः अस्ति तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताकाभावः अन्योन्याभावः इति तदेव अभावत्रयवारणाय विशेषणम् अभावत् केवलम् अभावत्वम् अत्र तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताकत्वे सति अभावत्वम् इति अस्ति लक्षणं तत्र तादात्म्यसम्बन्धावच्छिन्न अभावत्वम् अत्र उक्तौ अभाव त्रिषु अभावेषु अतिव्याप्तिर्भवति प्रागभावादि अभावेषु अतिव्याप्तिर्भवति अतः तत्र तद्वारणाय तादात्म्यसम्बन्धाचरणं प्रतियोगितागतम् इति दलं घटाभावान्न इति प्रतीतिविषये घटादिवारणाय विशेष्यं तत्र तादात्म्यसम्बन्धावच्छिन्नप्रतियोगिताविषयकज्ञानविषयत्वं द्वितीयदलं मास्तु अभावत्वं मास्तु तादात्म्यसम्बन्धावच्छिन्नप्रतियोगिताकत्वं तादात्म्यसम्बन्धावच्छिन्नप्रतियोगिताकत्वं नाम एवं तादात्म्यसम्बन्धावच्छिन्नप्रतियोगिताविषयकज्ञानविषयत्वम् इत्येवलम् इति चेत् पश्यतु इति चेत् अभावादिषु अतिव्याप्तिर्न भवति यतो तत्र तादात्म्यसम्बन्धाचरण इतर अभावेषु अतिव्याप्तं न भवति घटपटादौ अपि तादात्म्यसम्बन्धाचरण प्रतियोगिताविषयकज्ञानं न भवति इति चेत् तत्र उच्यते घटाभाववान् न इति बुद्धिः स्वीकृतं घटाभाववान् न तत्र घटाभाववान् न इत्यत्र भेदः अस्ति किल तर्हि तादात्म्यसम्बन्धावचरण प्रतियोगिताविषयिणी प्रतीतिः इयं किल तादात्म्यसम्बन्धावचरण प्रतियोगिताविषयकज्ञानम् इदं ज्ञानं भवति घटाभाववान् न इति ज्ञानं तद्विषयत्वं घटा घटेपि अस्ति तद्विषयत्वं सर्वत्र अस्ति किल ज्ञाने सर्वोपि विषयः घटः विषयः अभावः विषयः भेदः सर्वोपि विषयः तर्हि तद्विषयत्वं घटे अस्ति इति कृत्वा घटे अतिव्याप्तिः अतः तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताकत्वे सति अभावत्वं नाम प्रतियोगितानिरूपकत्वम् इति अर्थः लभ्यते तादृश प्रतियोगितानिरूपकत्वम् अभावे एव भवति इति कृत्वा अन्योन्याभावेव अत्र ग्राह्यः घटे तु तादृश प्रतियोगितानिरूपकत्वं नास्ति तादृश प्रतियोगितानिरूपक अभावत्वं घटे नास्ति इति कृत्वा तत्र घटे अतिव्याप्तं नास्ति इत्येवं रीत्या सप्तपदार्थाः निरूपिताः सर्वेषामपि पदार्थानाम् उक्तेष्वेव अन्तर्भावात् सप्तैव पदार्थाः इति सिद्धम् अतः इदानीं सप्त अन्ये दार्शनिकाः एतद् अतिरिक्ताः अपि पदार्थाः सन्ति इति वदन्ति तन्निराकरणार्थं सर्वेषामपि पदार्थानाम् उक्तेष्वेव अन्तर्भावात् तैः यद्य ये ये पदार्थाः उक्ताः ते अपि पदार्थाः
सप्तेष्वेव अन्तर्भवन्ति इति कृत्वा सप्तैव पदार्थाः इति सिद्धम् इति सप्तैव पदार्थाः इति सिद्धान्तं स्थिरीकरोति स्वसिद्धान्तं तदुच्यते ननु सादृश्यादीनाम् अतिरिक्तपदार्थानाम् अनिरूपणेन न्यूनता इत्यतः इदानीं सादृश्यमिति अतिरिक्तपदार्थः तैः अङ्गीकृतः मीमांसकैः तद् न निरूपितमस्ति अत्र इति चेत् तदेव उक्तं सर्वेषामपि सादृश्यमपि अत्रैव अन्तर्भव सप्तेष्वेव सप्तस्वेव तदपि अन्तर्भवति सादृश्यमपि तत्रैव अन्तर्भवति सप्तस् अन्तर्भवति किं सादृश्यं नाम किं तद्भिन्नत्वविशिष्टतद्गतभूयोधर्मरूपसादृश्यं सादृश्यं नाम किं तद्भिन्नत्वे सति तद्गतभूयोधर्मवत् किल चन्द्रैव मुखम् इति किल चन्द्रैव मुखं तर्हि चन्द्रसादृश्यं मुखे अस्ति चन्द्रसादृश्यं नाम किं मुखस्य चन्द्रसादृश्यं नाम किं चन्द्रभिन्नत्वे सति चन्द्रगतधर्मः तत्र अस्ति चन्द्रभिन्नः अयम् एवं चन्द्रगतधर्मः तत्र किञ्चिदस्ति तत्र मुखे आह्लादिकत्वम् आनन्द जनकत्वं चन्द्रः यथा आनन्दं जनयति तादृश आनन्दजनकत्वं मुखे अपि अस्ति मुखदर्शनेन तथा आनन्दं जनयति आनन्दः भवति तर्हि किं भवति चन्द्रभिन्नत्वे सति चन्द्रगत आनन्दवत्त्वम् अस्ति चन्द्रगतधर्मः आनन्दः तद्वत्त्वम् अत्र अस्ति मुखे अस्ति आनन्दो नाम कः सुखं सुखं गुणः गुणे अन्तर्भावः तत्र तत्र अन्तर्भावः कर्तुं शक्यते तर्हि अन्तर्गतसादृश्यं नाम किं प्रकृते गुणः अन्यत् किञ्चित् भिन्नं भिन्नं भवति किल घट किं घट इव कलशः इति उच्यते अथवा घट इव शरावः तर्हि तत्र किं भवति इत्युक्ते पृथिवीत्वं सादृश्यं भवति तयोः पृथिवीत्वं सादृश्यमस्ति पृथिवीत्वं तु जातिः जातो अन्तर्भावः किल घटभिन्नत्वे सति घटगतधर्मः पृथिवीत्वरूपधर्मः तद्वत्त्वं शरावादौ अस्ति इति कृत्वा अन्तर्गत पृथिवीत्वं तद्वत्त्वं पृथिवीत्वं पृथिवीत्वं नाम जातिः सामान्य अन्तर्भावः इत्येवं रीत्या तत्र तत्र अन्तर्भावः कर्तुं शक्यते इति अतः न अतिरिक्त तद्भिन्नत्वविशिष्ट तद्गतभूयोधर्मरूपसादृश्यस्यापि घटपटादिरूपत्वेन तत्तत् रूपत्वेन न अतिरिक्तत्वमेव न अतिरिक्तत्वम् एवम् अन्येषामपि तस्य अतिरिक्तत्वं नास्ति एवं सम्भवः ऐतिह्यम् इत्यादि अनुपलब्धिः इत्यादि न अनुपलब्धिः न सम्भवः ऐतिह्यं सर्वं प्रमाणादिकं प्रमाणं मया अन्यथा तन्नास्ति एवं शक्तिः इति अतिरिक्तपदार्थः इति तत् पूर्वमेव खण्डितमस्ति एवं रीत्या अतिरिक्तपदार्थानाम् एवमेव अतिरिक्तत्वं नास्ति सप्तस्वेव तेषाम् अन्तर्भावः कर्तुं शक्यते इति अन्येषामपि इतः परं निगमनं करोति कणादन्यायतयोः बालव्युत्पत्तिसिद्धये अन्नम्भट्टे अन्नम्भट्टेन विदुषा रचितः तर्कसङ्ग्रहः इति तदर्थं कणादस्य कणादन्यायमतयोः इत्यस्ति काणादन्यायमतयोः बालव्युत्पत्तिसिद्धये इति तत्र काणादं नाम कणादस्य इदं काणादम् इति कणादस्य इदं काणादं काणादन्यायमते इति द्वन्द्वगर्भ कर्मधारयः इत्युक्ते कणादशब्द एवं कणादप्रोक्तगौतमप्रोक्तमतयोः इति यावत् इत्युक्ते कणादशब्दस्य कणाद कणादप्रोक्तम् इत्यर्थः कणादशब्दस्य कणादशब्दस्य कणादप्रोक्तम् इत्यर्थः न्यायशब्दस्य गौतमप्रोक्तम् इत्यर्थः तर्हि कणादप्रोक्तं गौतमप्रोक्तं च कणादगौतमप्रोक्तौ द्वन्द्वसमासः तत्र कणादद्वन्द्व कणाद कणाद न्याय न्यायौ च अमू मते इति कणाद कणादन्यायमते तयोः इति मतयोः इति सप्तमी इति तत्र द्वन्द्वघटितकर्मधारयसमासः आदौ द्वन्द्वसमासः काणादशब्दन्यायशब्दयोः द्वन्द्वसमासः तदनन्तरं मतशब्देन मते इति शब्देन द्वन्द्व कर्मधारयसमासः क्रियते इति अतः द्वन्द्वगर्भकर्मधारयः तर्हि कणादप्रोक्तगौतमप्रोक्तमतयोः इति अर्थः लभ्यते इति काणादन्यायाभिन्न काणादन्यायाभिन्नमतद्वयविषयक इदानीं सम्पूर्णस्य श्लोकस्य इदम् उच्यते शब्दबोधः उच्यते इदानीं पश्यतु
काणादन्यायाभिन्नमतद्वय विषयक इदानीं किमस्ति काणादन्यायमतयोः बालव्युत्पत्तिसिद्धये अन्नम्भट्टेन विशारचित तर्कसङ्ग्रहः इति अस्ति किल तत्र काणादन्यायमतविषयकव्युत्पत्तिः बालस्य कृते सिद्ध्यर्थम् अन्नम्भट्टेन तर्कसङ्ग्रहग्रन्थः रचितः इति बालानां व्युत्पत्तिसिद्ध्यर्थं काणादन्यायमतविषयकव्युत्पत्तिः व्युत्पत्तिसिद्ध्यर्थं पदार्थज्ञानसिद्ध्यर्थं तत्र अन्नम्भट्टेन अयं ग्रन्थः रचितः इति तर्हि साधुबोधायुक्तं भवति काणादन्यायाभिन्नमतद्वयविषयक सप्तमी अस्ति किल सप्तम्या विषयत्वमर्थः अतः मतद्वयविषयक विषयिणी या बालसमवेताभिन्नव्युत्पत्तिः बालव्युत्पत्तिः इत्यस्ति किल बालव्युत्पत्तिः इत्यस्य बालस्य व्युत्पत्तिः बालव्युत्पत्तिः तर्हि बालसमवेतव्युत्पत्तिः इत्यर्थः व्युत्पत्तिर्नाम पदार्थज्ञानं तर्हि ज्ञानं तु गुणः गुणस्तु समवायसम्बन्धेन भवति आत्मनि बालात्मनि तर्हि बालसमवेता व्युत्पत्तिः व्युत्पत्तिः ज्ञानं किं विषयकं काणादन्यायमतविषयकम् अतः काणादन्यायाभिन्नमतद्वयविषयक बालसमवेताभिन्ना व्युत्पत्तिः तादृशव्युत्पत्तिसिद्धये इत्यस्ति किल चतुर्थी अस्ति चतुर्थ्याः प्रयोजकत्वम् अर्थः अथवा प्रयोज्यत्वम् अर्थः इति स्वीकृतं तर्हि व्युत्पत्तिप्रयोजकः क व्युत्पत्तिसिद्धि सिद्धौ प्रयोजकः प्रयोजकं किम् इत्युक्ते अन्नम्भट्टस्य रचनं किल अन्नम्भट्टस्य एतद् ग्रन्थरचनेन अस्माकं किं भवति व्युत्पत्तिः सिद्ध्यति तर्हि व्युत्पत्तिप्रयोजिका अन्नम्भट्टस्य रचनं तदेव उच्यते सिद्धप्रयोजिका प्रयोजक अन्नम्भट्टाभिन्नविद् अन्नम्भट्टेन विदुषा इत्यस्ति किल तर्हि अन्नम्भट्टाभिन्नाः विद्वान् तादृशविद्वन्निष्ठतृतीयाः अत्र निष्ठत्वमस्ति निष्ठ भूतकालीनकृति रचितः इत्यस्ति तत्र तत्र प्रत्ययेन भूतकालीनत्वं लभ्यते अतः भूतकालीनकृतिविषयः भूतकालीनकृतिः कृतिविषयः रचितः इत्यस्य भूतकालीनकृतिविषयः इत्यर्थः सा कृतिः किन्निष्ठः अन्नम्भट्टनिष्ठः तर्हि अन्नम्भट्टाभिन्नविद्वन्निष्ठ सा विद्वान् अतः विद्वन्निष्ठ कृतिविषयता कृतिविषयता कुत्र अस्ति रचिता रचितः कः तर्कसङ्ग्रहः अतः कृतिविषयाभिन्न एवं कृतिविषयः इत्यर्थः रचितः इत्यस्य तर्हि कृतिविषयविषयाभिन्नः कः कृतिविषयः कः तर्कसङ्ग्रहः ग्रन्थः अतः तर्कसङ्ग्रहाख्यग्रन्थः विषयाभिन्नः तर्कसङ्ग्रहाख्यग्रन्थः इत्यन्वयबोधः इति तस्य अन्तिमश्लोकस्य विवरणं कृतम् अनेन तर्कसङ्ग्रहग्रन्थस्य न्यायबोधिनीग्रन्थः समाप्यते एकः मङ्गलश्लोकः क्वचित् पुस्तके अस्ति क्वचित् नास्ति कृष्णावलम्बिनो गाः पुषो गोवर्धनस्तमभ्यर्चन् विपुलाभिः रसभाजनजनितबुधेन्द्रस्तवाभिः बुधेन्द्रस्तवाभिः रचनाभिः इत्यस्ति सामेव अभिप्रायः इत्युक्ते किमस्ति इत्युक्ते कृष्णस्य स्तुतिः कृष्णस्य अर्चना पूजां करोति गोवर्धनः इति स्वीय अत्र द्विधा व्याख्यानं क्रियते पर्वतगोवर्धनपर्वतः पर्वतार्थकः एकः प्रकारः अनन्तरं गोवर्धनसुधिः किल अस्य गोवर्धनसुधिः अस्ति अतः तस्य तद्विषयकः अपि अस्ति तदेव कृष्णावलम्बिनः गाः गाः नाम इन्द्रियाणि पर्वतपक्षे गाः नाम गौ किल ते सर्वे तावत् कृष्णावलम्बिनः सन्ति पर्वतोपि भवति एवं एतेषाम् इन्द्रियाण्यपि हंसकर्तॄणाम् इन्द्रियाण्यपि कृष्णावलम्बिनः एव वर्तन्ते अपि च अवलम्बिनस्सन् ते किं कुर्वन्ति इत्युक्ते विपुलाभिरसभाजन जनितबुधेन्द्रस्तवरचनाभिः तम् अभ्यर्थयन् कृष्णं ते पूजितवन्तः कथं पूजितवन्तः विपुलाभिरसभाजनजनित इत्युक्ते तत्र किमस्ति समीचीनभक्तिरसादि भक्तिरसादिना विपुलभक्तिरसादिना किं जनितः स्तवः किं जनितः स्तवः कस्य स्तवः बुधेन्द्रस्तवः बुधेन्द्रः कृष्णः कृष्णविषयकस्तवः तादृश स्तवाभिः रचनाभिः किल तादृश स्तोत्रैः तं कृष्णम् अभ्यर्चयन् एते गोवर्धनः इति अत्र विपुलाभिः पर्वतपक्षे तावत् इदम् अचेतनं चेदपि अर्चनं कथं करोति इत्युक्ते तैः तत्र गोप
गोपीजनैः तत्र रचितैः तैः तेषां मुखात् जनितैः स्तुतिभिः तम् अभ्यर्थयन् इति अर्थवर्णनं कृतम्। अत्र ग्रन्थपक्षे तु एवं विपुलाभिः रसभज भाजन विपुलाभिः इत्यनेन पण्डित महद्भिः पण्डितैः अङ्गीकृतैः पदार्थैः सह जनित बुधेन्द्रस्तवाभिः रचनाभिः पदार्थज्ञानप्रयोजिकरचनादिभिः किं तं कृष्णम् अभ्यर्थयन् इति वर्णनं क्रियते। अहं तु सम्यक् तथा विवरणं न जानामि, आपाततः तत्र विवरणं कृतवान्। क्वचित् पुस्तकेपि अयं श्लोकः न दृश्यते इति, अतः कृष्णनमस्कारपूर्वकं तत्र ग्रन्थस्य समाप्तिः, कृष्ण अर्चनपूर्वकं ग्रन्थसमाप्तिं कृतवान् ग्रन्थकारः इति। अमुं स्वर्णमयम् अवकाशं दत्तवद्भ्यः अधिकारिभ्यः, विशिष्य संस्कृत श्री अहोबिलमठ आदर्श संस्कृतमहाविद्यालय अधिकारिभ्यः, एवं केन्द्रीय सर्वकलाशाला अधिकारिभ्यः, एवं सावधानेन श्रुतवद्भ्यः छात्रेभ्यः अपि मदीयान् प्रणामपूर्वकान् धन्यवादान् व्याहृत्य विरमामि। धन्यवादाः, महाभागाः। श्रोतॄणां कृते इयं सूचना, सन्देहाः सन्ति चेत् वक्तुं शक्नुवन्ति भवन्तः, अन्यूं कृत्वा पृच्छन्तु, अध्यापकाः समाधानं वदन्ति भवतां प्रश्नस्य। प्रश्नाः सन्ति चेत् पृच्छन्तु, सङ्कोचः मास्तु, कुत्रचित् अवगतिर्नास्ति चेदपि किञ्चित् पृच्छन्तु, तत्रापि किञ्चित् स्पष्टीक्रियते। यदि अवकाशः नास्ति तर्हि आन्लैन् माध्यमेन अपि वाट्सप् द्वारा अपि प्रेषयन्तु, अहं तस्य समाधानं दातुं प्रयत्नं करिष्यामि। एवं शक्यते, प्रायः वाट्सप् ग्रूप् मध्ये प्रष्टुं शक्नुवन्ति। एतावत्कालपर्यन्तम् अस्माकं प्रार्थनाम् अङ्गीकृत्य अस्मभ्यं पाठितवन्तः अस्माकम् आचार्याः गोपालदेशिकन् महाभागाः, कलाशालापक्षतः धन्यवादान् वितीर्य निमेषद्वयाभ्यन्तरे समापनसमारोहं भविष्यति अस्याः कार्यशालायाः इत्युक्त्वा विरम्यते। धन्यवादः, धन्यवादः, धन्यवादः सर्वेभ्यः, धन्यवादः, नमस्कारः। अभेदिले गारुडशैलमध्ये कृपावशात्कल्पितसन्निधानं लक्ष्म्या समालिङ्गितवामभागं लक्ष्मीः नृसिंहं शरणं प्रपद्ये। सभायै नमः। एकादशदिवसीय अन्तर्जालीय राष्ट्रियतर्कसङ्ग्रहन्यायवेदिन्याः कार्यशालायाम् अस्यां समापनसमारोहे वयं स्मः। अस्मिन् सन्दर्भे अध्यक्षपदवीम् अलङ्कर्तुं समागताः सन्ति, अत्र विराजमानाश्च सन्ति महाविद्वांसः आचार्य कालेभौमः स्वभते स्वामिनः, एवमेव कुञ्चिकाभाषणाय अत्र समागताः सन्ति अस्माकं कलाशालायाः प्रांशुपालाः डाक्टर् एस् वरदगोपालकृष्णन् महाभागः। अयं च कार्यक्रमः वैदिकप्रार्थनया आरभ्यते। वैदिकप्रार्थनां कर्तुम् अहं कलाशालापक्षतः अनुरुन्धे अस्माकं व्याकरणविभागीय अध्यापकान् श्रीधर स्वामिमहाभागान्। लक्ष्मीसको नरहरिः सदयः सदात्मान् अव्याधगोभिलपदोदितदिव्यमूर्तिः योवंशटारिमुखदेशिकरूपधारी लोकान् पुनातु निजसञ्चरणेन धन्यान्। लक्ष्मीसको नरहरिः सदयः सदात्मान्
अव्याधको बिलपदोदित दिव्यमूर्तिः यो वंशटारी मुखदेशिक रूपधारी लोकान् पुनात् निज संचरणेन धन्यान्। धन्यवादाः। अग्रिमः कार्यक्रमः स्वागतभाषणम्। स्वागतभाषणं विधातुं कलाशालापक्षतः अनुरुन्धे अस्माकं गुरुवर्यान् नीडामङ्गलं लक्ष्मीन्द्रसिंहस्वामिनः पाठयन्ति। नमो नमः लक्ष्मीनरसिंह। अयं प्रणमामि। केन्द्रीयसंस्कृतविश्वविद्यालय अनुदानेन प्रचाल्यमाना इयम् एकादशदिवसीयकार्यशाला अद्य समापनसत्रे इदानीम् अस्ति। तदर्थं समागताः सन्ति अहोबिलमठस्य आस्थानविद्वांसः वेदवारिधिः डाक्टर् पि रामानुजं स्वामिनः। अत्र एतेषाम् अत्र समापनसत्रे मम आह्वानम् उचितम् इत्यत्र कारणमस्ति, ते तावत् सीडाक् मध्ये मुख्यकार्यरताः बेङ्गलूर् मध्ये कार्यरताः आसन्। ते तावत् पराङ्गुसाचार्य इन्स्टिट्यूट् इति वैदिकसंस्थामाध्यमेन अन्तर्जालमाध्यमेन बहूनां कार्याणां कर्तारः वर्तन्ते। एवं महाविद्वांसः बहुषु शास्त्रेषु पारङ्गताः वर्तन्ते। ते तावत् अत्र समागताः इति अस्माकं मोदप्रमोद आनन्दजनकः अयं विषयः। तेषां कृते सर्वेषां पक्षतः स्वागतकुसुमानि तेषां पादारविन्दयोः समर्पयामि। अनन्तरम् अत्र समागतानां सर्वेषां भागगृहीतॄणाम् एवम् अस्माकं कलाशालायाः प्रांशुपालानां सर्वेषाञ्च अध्यापकानाम् एवं भागगृहीतॄणां सर्वेषाञ्च सर्वेषां पक्षतः स्वागतवचांसि समर्पयामि। धन्यवादाः। अस्माकं कलाशालायाः प्रांशुपालाः डाक्टर् एस् वरदगोपालकृष्णन्महाभागाः सम्प्रार्थ्यन्ते कार्यशालायाः अस्याः कुञ्चिकाभाषणपूर्वकं विवरणं प्रदातुं सम्प्रार्थ्यन्ते। श्रीमते श्रीलक्ष्मीन्द्रसिंहपरब्रह्मणे नमः। श्रीमते शिवन् षडभोवि श्रीरङ्गनाथषडभोवितीन्द्रमहादय श्रीमते शिवन् षडभोवि श्रीश्रीरङ्गषडभोवितीन्द्रमहादेशिकाय नमः। श्रीमते शिवन् षडभोवि श्रीवीरराघवषडभोवितीन्द्रमहादेशिकाय नमः। श्रीमते शिवन् षडभोवि श्रीवेदान्तदेशिकतीन्द्रमहादेशिकाय नमः। श्रीमते शिवन् षडभोवि श्रीलक्ष्मीन्द्रसिंहदिव्यपादुकासेवक शिवन् षडभोवि श्रीनारायणयतीन्द्रमहादेशिकाय नमः। श्रीमते शिवन् षडभोवि श्रीरङ्गनाथ यतीन्द्रमहादेशिकाय नमः। श्री अघोबिलमठीय मधुरान्तकस्थ श्री अघोबिलमठीय आदर्श संस्कृत महाविद्यालयद्वारा एकादश दिवसीय अन्तर्जालीय तर्कसङ्ग्रह न्यायबोधिन्यां राष्ट्रीय कार्यशाला प्रवर्तिता आसीत्। अस्याञ्च अस्मिन् कार्यक्रमे आदौ इदानीं श्रीमद् अघोबिलमठे षट्चत्वारिंशत् पट्टे मूर्धाभिषिक्तैः शिवन्द्रोपि श्रीरङ्गनाथ यतीन्द्रमहादेशिकैः अनुग्रहभाषणं कृतमासीत्। एवमेव सन्निधिस्वीकार्यं स्वामिनः डाक्टर् सि उ ए तेवनालाहं पद्मनाभं महादेशिकैरपि अनुग्रहभाषणं कृतमासीत्। अनन्तरम् अस्यां कार्यक्रमे प्रथमं तत्र आरम्भसमारोहे कुञ्चिकाभाषणं कृतवन्तः श्री कर्णाटकसंस्कृतविद्यालयकुलपतिचराः इदानीं तिरुपति राष्ट्रीयसंस्कृतविद्यालये विशिष्टाद्वैतवेदान्तविभागे प्रकाशमानाः विराजमानाः चतुःशास्त्रपारङ्गताः विशिष्य तर्कशास्त्रे अपरकथातरचक्रवर्तिनः डाक्टर् प्रोफेसर् के इ देवनाथाचार्यमहाभागाः कुञ्चिकाभाषणम् अकुर्वन् आरम्भदिने। अनन्तरम् अस्मिन् सत्रे उपन्यासं
कृतवन्तः न्यायबोधिन्याम् अक्टोबर् त्रिंशत् तारिकातः नवम्बर् एकतारिकापर्यन्तं श्री उवे के टि नरसिंहन् महाभागाः आदितः असम्भवनिरूपणादारभ्य आकाशलक्षणादारभ्य अनन्तरं पाकनिरूपणादारभ्य बुद्धिविभागपर्यन्तं सम्यक् तत्र छात्रान् सर्वान् तत्र बोधितवन्तः एवमेव नवम्बर् द्वितीयतारिकादारभ्य पञ्चमदिनतारिकापर्यन्तं ब्रह्मश्री नवीन् महाभागाः यथार्थानुभवादारभ्य समवायनिरूपणपर्यन्तः भागः एवमेव असमवायिकारणादारभ्य सविकल्पनिरूपणपर्यन्तो भागः एवं प्रत्यक्षसन्निवेशादारभ्य परामर्शलक्षणपर्यन्तो भागः व्याप्तिलक्षणादारभ्य केवलव्यतिरेकनिरूपणपर्यन्तो भागः सम्यक् तत्र एतैः तत्र बोधितमासीत्। एवमेव षट्तारिकातः अद्यदिनपर्यन्तं श्री उवे के ई गोपालदेशिकन् महाभागैः श्री उवे गोपालदेशिकन् महाभागैः पञ्चलक्षणादारभ्य उपमानखण्डपर्यन्तो भागः एवमेव शब्दखण्डादारभ्य धर्माधर्मनिरूपणपर्यन्तो भागः भावनातः ग्रन्थस्य समाप्तिपर्यन्तो भागः सम्यक् तत्र बोधितमासीत्। एते सर्वेपि ये तत्र न्यायबोधिन्याम् अस्यां कार्यशालायां तत्र बोधनं कृतवन्तः ते सर्वेपि पूर्वोक्त अपरगदाधरचक्रवर्तीमहाभागैः देवनाथाचार्याणां सन्निधावेव एते त्रयेपि साक्षात् परम्परया वा न्यायशास्त्रम् अधीतवन्तः इति विशेषोऽयं विषयः। अयम् उक्तञ्च महनीयैः कणादं पाणिनीयञ्च सर्वशास्त्रोपकारकम् इति। अतः न्यायशास्त्रम् अतीव तत्र सर्वैः तत्र अभ्यसनीयं, विशेषतः वेदान्तशास्त्रे यैः यैः तत्र सम्यक् व्युत्पत्तिः सम्पादनीया भवति तर्हि तैः विशेषतः न्यायशास्त्रे किञ्चित् विशेषः परिचयः कर्तव्यो भवति, अनिवार्यं भवति। चतुष्वपि शास्त्रेषु तत्र प्रकरणग्रन्थेषु समतया तत्र व्युत्पत्तिः सम्पादनीया, विशेषतः तत्र न्यायशास्त्रे तत्र व्युत्पत्तिः तत्र सम्यक् तत्र भवितव्या इति तत्र बहवः तत्र पण्डितप्रकाण्डाः तत्र वदन्ति। अतैव उक्तं कणादं पाणिनीयञ्च सर्वशास्त्रोपकारकम् इति। अतः न्यायबोधिनी विषये यतोहि तत्र न्यायबोधिनीग्रन्थः किमर्थम् अस्माभिः नियोजितः इति चेत् तर्कसङ्ग्रहस्य बहूनि तत्र व्याख्यानग्रन्थानि सन्ति, तथापि न्यायबोधिनी इत्ययं व्याख्यानग्रन्थः नवीनतर्के व्युत्पत्तिसम्पादनाय अतीव तत्र उपयोगः भवति इति धिया देवनाथाचार्यैः तत्र उक्तमासीत्। तेषां नियोग आदेशानुसारमेव इयं तत्र राष्ट्रीयकार्यशाला तत्र न्यायबोधिन्यां तत्र कृतमासीत्। तर्ककर्कशविषयः अयं यैः तत्र अस्यां कार्यशालायां न्यायबोधिन्यां तत्र बोधितमासीत् सर्वेपि द्राक्षापागवत् उपन्यासं कृतवन्तः। तत् सर्वमपि ये तत्र अस्मिन् विषये अस्मिन् विषये तत्र भागं गृहीतवन्तः ते सर्वेपि जानन्त्येव। अतः तस्मिन् विषये तेषां सर्वेषां कृते अहं तत्र मम कार्तज्ञं निवेदयामि। विशेषतः अद्य अस्मान् तत्र अनुग्रहभाषणेन तत्र अस्मान् तत्र अनुग्रहीतुं तत्र आगतवन्तः सन्ति चतुःशास्त्रपारङ्गताः सलक्षणघणपाठिनः, विशेषतः तत्र व्याकरणशास्त्रे वेदान्तशास्त्रे च विशेषनैपुण्यं तत्र सम्पादितवन्तः, विशिष्य तत्र कम्प्यूटर् शास्त्रे च विशेष तत्र प्रतिभां तत्र सम्पादितवन्तः सन्ति श्री सोहकर्तृ श्रीरामानुजमहादेशिकाः। तेषां चरणकमलयोः मम प्रणामान् अहं समर्पयामि। एतावता कालेन अयं कार्यक्रमः सम्यक् तत्र आचार्याणाम् अनुग्रहवशेन सुसम्पन्नः भवति इति विज्ञाप्य एतावत्पर्यन्तं मम अवकाशं दत्तवद्भ्यः सर्वेभ्यः धन्यवादान् समर्प्य मम वाचम् इदाहं समापयामि। स्मृते शिवन् श्रोभि श्रीरङ्गनाथ श्रोभि दीन्द्रमहादेशिकाय नमः। धन्यवादः। कुञ्चिका भाषणविवरणेन अस्मान् अनुगृहीतवद्भ्यः रांशुपालमहोदयेभ्यः धन्यवादः। इदानीं
अध्यक्षाः अस्माकम् आचार्य सार्वभौम सोहतु स्वामिनः सम्प्रार्थ्यन्ते अध्यक्षभाषणेन अस्मान् अनुगृह्णन्तु इति। आचार्याः भूय भक्तिः परा मे ज्वलति सकलवित् सार्वभौमेति भद्रे पत्यो सर्वस्य मृत्योर्मृतिकृति विनदानन्दकन्दे मुकुन्दे श्रीरङ्गनाथषटकोपयतीन्द्रदृष्टं लक्ष्मीन् सिंहषट्चित्करुणैकपात्रं श्रीरङ्गदीर्घघुरात् षटकोपहृद्यं वेदान्तदेशिकेतीन्द्रमहं प्रपद्ये श्रीमद्रङ्गषटारिसंयमीवराल्लब्धागवान् तत् श्रीमद्वीरघुद्वहाद्यषटचित्पादारविन्दाक्षयम् श्रीमद्वेदवतं सदेशिकयतेः कारुण्यवीक्षास्पदं सेवे रङ्गधुरीण शासनवशं नारायणं योगिनं वेदान्तदेशिक इतीन्द्रकटाक्षलब्धत्रयं तसारमनमद्यगुणं बुधाग्र्यं नारायणाद्य ऋतुकृपाभिषिक्तं श्रीरङ्गनाथ इति शेखरमाश्रयामः। नमस्सर्वेभ्यः। अद्य मधुरान्तकस्य आदर्शसंस्कृतविश्वविद्यालयतः एकादशदिवसीयः कश्चन कार्यक्रमः न्यायशास्त्रे तर्कसङ्ग्रहस्य न्यायबोधनीयव्याख्यानम् आदाय बहुभिः विद्वत्तल्लजैः कारितः तस्य इदानीं समापनं भवति। तत्र यद्यपि श्रीपद्मनाभाचार्यमहाशयाः आगमिष्यन्ति इति तत्र निर्दिष्टमासीत्, प्रायः ते नागताः इति भाति। तथापि अहम् अस्मिन् विषये किञ्चित् तत्र भागग्रहीतॄणां कृते ज्ञापयितुमिच्छामि। आधुनिकजगति शास्त्राणाम् उपयोगः कथं भवितुमर्हति इति विषये यदि ते किञ्चित् चिन्तां कुर्वन्ति। शास्त्रीयपद्धत्या शास्त्राध्ययनं प्रचलत्येव, तदद्यापि अस्माभिः दृष्टमस्ति, अस्मिन् कार्यक्रमे च दृष्टमस्ति। तथापि अद्यत्वे कश्चन आवश्यकः अंशः सर्वत्र श्रूयते अस्माभिः। अहं लौकिकक्षेत्रेपि बहुकालम् आसम् इति कृत्वा तत्र तत्र मया एतत् श्रुतमस्ति। पण्डिताः ग्रन्थस्य विषये बहु पारङ्गताः भवन्ति, अपि तु तेषाम् आधुनिकजीवने कथम् उपयोगः इति विषये तैः चिन्ता करणीया। यद्वा शास्त्रग्रन्थानामेव नूतनशैल्या आधुनिकशैल्या इति विवरणादिकं क्रियते, न केवलं पङ्क्तिपठनेन, पङ्क्तौ विद्यमानानाम् अर्थानाम् उद्बोधनार्थम् आधुनिकसौकर्य उपयोगं यदि ते कुर्वन्ति, यथा सङ्गणकयन्त्रादिकम् उपयुज्यते चेत् न्यायशास्त्रस्य अत्यन्तम् अपेक्षा विद्यते। कम्प्यूटर् शास्त्रेपि न्यायस्य नाम ग्रन्थस्य उपयोगः साक्षात् न भवति, ग्रन्थस्य विषयाणां यन्त्रस्य अनुकूलदशया परिवर्तनं यदि क्रियते। कम्प्यूटर् यन्त्रद्वारा अस्माभिः यदुच्यते, तर्कसङ्ग्रहे किञ्चित् वाक्यमस्ति, तदर्थं व्याख्यानमस्ति न्यायबोधिन्यां, तत्र च प्राचीनन्याय नवीनन्यायभेदेन बहुधा कोलाहलः दृश्यते अस्माभिः। एतत् सर्वं यदि आधुनिकानां कृते उपयुक्तं भवेत्, तत्र कैश्चित् पाश्चात्यैः भाषान्तरं कृतं, तेन अधिकं प्रयोजनं नास्ति, भाषान्तरणं नेष्यते, अपि तु प्रकारान्तरेण बोधनम् इष्यते। प्रकारान्तरं नाम एवं भवति, मया बहुत्र वेद अध्यापनकाले वेदमन्त्राणामपि किञ्चित् कोष्टकरूपेण, टेबल् रूपेण, यद्वा चित्ररूपेण, यद्वा विभिन्नप्रकारेण अत्र ये अंशाः निहिताः तेषां मनसि सम्यक् निधानार्थं बहवः नूतनमार्गाः अस्माभिः अन्विष्यन्ते। तादृशमपि यदि भवति तर्हि आधुनिकाः अपि तत्र श्रद्धां वहेयुः। शास्त्रेषु महती शक्तिरस्ति, अपि तु तस्य उपयोगः सर्वेषां न भवति इति जनानां वादः वर्तते। अतः यदि अनेनैव साकम् इदानीम् अहं पश्यामि तत्र मधुरान्तकपाठशालायामपि आन्लैन् प्रोग्राम्स् भवन्ति, तर्हि तैरपि आधुनिक
सङ्गणकादियन्त्राणाम् उपयोगः क्रियते एव तर्हि तत्रैव न केवलं सम्पर्कार्थम् अपि तु यदि विश्लेषणार्थमपि उपयुज्यते शास्त्रगतवाक्यानां वाक्यार्थानां यथा सामान्येन एवं वदामः कस्यचित् पदार्थस्य उद्देशलक्षणपरीक्षाक्रमेण न्यायशास्त्रं प्रवर्तते पूर्वम् उद्देशः कृतः षोडशपदार्थानाम् उद्देशः कृतः सूत्रकारेण तदनन्तरम् एकैकस्य लक्षणं तावद् विहितं लक्षणस्य परीक्षा क्रियते परीक्षाकरणसमये अव्याप्ति अतिव्याप्ति असम्भवादिदोषाणां वारणं यथा स्यात् तथा लक्षणस्य परिष्कारः क्रियते तत्रैव आधुनिकानामपि महती अपेक्षा वर्तते यदि एषा प्रक्रिया अस्माभिः सम्यक् अवगता भवेत् भाषा तावत् संस्कृतमिति न संस्कृतमिति न अन्यदपि भाषा नास्ति कम्प्यूटर् यन्त्रस्य भाषैव नास्ति केवलं सङ्ख्यायाः आधारेण कार्यं करोति तत्र शून्यं वा एकं वा अंशद्वयमेव अङ्कद्वयमेव उपयुज्यते कम्प्यूटर् यन्त्रे अपि तु तैः सङ्ख्याविशेषैः किं किं बोध्येत इति विषये तत्र मितिरेव नास्ति अस्माभिः वेदविषयेपि वेदगतस्वराणामपि कम्प्यूटर् यन्त्रद्वारा योजनं कृतमस्ति तेन किं भवति कुत्र कस्यचित् शब्दस्य विभिन्नस्वरेण प्रयोगः अस्ति स्वरात् अर्थभेदः कथम् इत्यादि द्रष्टुं शक्यम् एवं रूपेण एकैकस्यापि शास्त्रस्य तच्छास्त्रगतप्रमेये प्रमेयविषये यदि कश्चित् तलस्पर्शि ज्ञानं सम्पादयितुम् इच्छति मार्गद्वयं भवितुमर्हति एकः मार्गः सम्यक् ज्ञातः प्राचीनक्रमेण संस्कृतभाषया ग्रन्थानां पर्यालोचनेन क्रियते वाक्यार्थस्पर्धा वाक्यार्थ सभासु भवति इत्यादि भवतु पश्यामः तदतिरिच्यापि सामान्येन बालकानां यूनामपि अस्मिन् विषये संस्कृतगतशास्त्रे निहितानाम् अनर्घाणां विषयाणां मध्ये कञ्चिदपि वयं यदि सूचयितुं शक्नुमः तत्र एकः ग्रन्थः प्रायः शतवर्षात् पूर्वं मैसूरुनगरे प्रसिद्धाः पण्डिताः आसन् लक्ष्मीपुरं श्रीनिवासाचार्याः इति ते तस्मिन् काले मीमांसकाः आसन् महाराजा सर्वकलाशालायां मीमांसायाः अध्यक्षाः आसन् अपि तु सर्वशास्त्रेषु अपि पारङ्गताः तैः एकः ग्रन्थः लिखितः विद्यते अत्यन्तम् उपयुक्तः वर्तते सर्वेषां शास्त्राणां कृते अत्यन्तम् उपयुक्तः विद्यते ते तस्य नाम एवं रक्षित एवं कृतवन्तः माने मेये रहस्ये श्लोकवार्तिकम् इति तस्य ग्रन्थस्य नाम तैः दत्तं तत्र प्रमाणानां विषये प्रमेयाणां विषये प्रयोजनस्य विषये एवं त्रेधा विभज्य सर्वसिद्धान्तानां सङ्ग्रहः तैः समीचीनतया कृतः विद्यते यथा श्रीमद्वेदान्तदेशिकैः परमद्भङ्गे प्रस्तावः कृतोऽस्ति विभिन्नसिद्धान्तानां परिचयः तत्रत्यदोषाः अनन्तरम् अस्मत्सिद्धान्ते तेषां निवारणं कथं भवति इत्यादि सर्वदर्शनसङ्ग्रहादपि अधिकतया सम्यक् सर्वसिद्धान्तानां विषये विमर्शः कृतः तत्र सर्वत्र आधारभूतः न्याय एव भवति न्यायस्य आधारेणैव ज्ञानस्यैव विभागः सम्यक् अवगतिः तत्रत्यविशेषः तत्र परीक्षादिकं तत्र निर्दोषपरिष्कारकरणम् इत्यादि कार्येषु आधुनिकैरपि आधुनिकयन्त्रादिसौकर्येणापि किञ्चित् अस्माकं दार्ढ्यं भवितुं शक्यते विभिन्नप्रश्नाः उत्थापयितुं शक्यन्ते यन्त्रद्वारा तर्हि अस्मिन्नेव क्रमे यदि एषा पाठशाला आगामिनि काले न केवलं ग्रन्थानां पारम्परिकपाठम् अपि तु आधुनिकप्रयोगविषयेपि प्राक्टिकल् युटिलिटि इति वदामः तत्र एकः अंशः प्रायः सर्वैः ज्ञातं वा न वा न जाने कश्चन जपान् देशीयः पुण्यपत्तने आगत्य प्रायः त्रिंशद्वर्षात् पूर्वम् अहं यदा क्रीडा पुणे मध्ये आसं तत्समये सः तत्र पि एच् डि कुर्वन् आसीत् पुण्यपत्तने पुणे यूनिवर्सिटि मध्ये न्यायशास्त्रे तेन पि एच् डि कृतं तस्य नाम भवति तोषिहिरो वादा इति तेन तस्य पि एच् डि थीसिस् एकं लिखितं
तत् अत्यन्तम् उपयुक्तं विद्यते पारम्परिकविदुषामपि तेन एवं कृतं प्रत्येकस्य वाक्यस्य किमपि डायग्राम् रूपेण तत्र वाक्ये किमुच्यते अव्याप्ति अतिव्याप्ति असम्भवादिकं वाक्यं प्रदर्शयति अपि तु अस्य वाक्यस्य अर्थः एवं ज्ञातुं शक्यते किमपि एकं चित्रं सः लिखति अस्मिन् मध्ये विभिन्नस्थानेषु विभिन्न अंशाः भवन्ति तेषां सम्बन्धः एवं भवति तत्र अनुमानमेवं भवति प्रत्यक्षेण यत् ज्ञायते शब्दादेवं लभ्यते तान् सर्वान् एकत्रीकृत्य समावेशेन किं किम् अस्माभिः निर्धारयितुं शक्यते किं न शक्यते इत्यादि बहुतेन बहु अत्यन्तसमीचीन रिपोर्ट् तेन कृतं थीसिस् तेन कृतमासीत् तदनन्तरं बहवः तद्विषये कार्यं कृतवन्तः तत्र एकः अंशः अवधेयः सम्पूर्णतया नूतनमार्गेण शास्त्रीयमेव ज्ञानं सः प्रतिपादितवान् इत्येव सर्वैः सः तत्समये बहुमानं लब्धवान् एतत्तु आवश्यकम् अस्माकमपि इदानीं लक्ष्मीपुरं श्रीनिवासाचार्यैः सर्वसिद्धान्तसङ्ग्रहरूपेण एषः ग्रन्थः लिखितः अस्ति मानमेयरहस्य श्लोकवार्तिकम् इति तद् यदि सर्वशास्त्रज्ञैः तद् ज्ञातव्यं भवति सर्वशास्त्राणां सङ्ग्रहः विद्यते तत्र तैः एवं कृतम् एकैकस्य सिद्धान्तस्य विषये तेषां प्रक्रिया का भवति ते कुतः किञ्चित् अभ्युपगतवन्तः तेषां ग्रन्थे एतत् कुत्र लभ्यते इति सर्वत्र आकरनिर्देशपुरस्सरम् एतत्तु श्लोकरूपेण विद्यते तत्र षट्सहस्राधिकं श्लोकास्सन्ति षट्सहस्राधिकं श्लोकास्सन्ति तत्र प्रत्येकस्य विषये पञ्चाशत् पञ्चविंशत्युत्तरशतं विषयाः तैः गृहीताः यथा प्रमाणमित्येव एकः विषयः प्रमेयमित्यन्य कर्म इत्यन्यत् आत्मा इत्यन्यत् एव अदृष्टम् इत्यन्यत् एवं रूपेण एकैकविषयं गृहीत्वा अस्मिन् विषये के के सिद्धान्तिनः किं किं वदन्ति कुतः तथा वदन्ति तेन किं प्रयोजनं सः कमपि न दूषयति तत् कस्यापि सिद्धान्तस्य दूषणं न करोति अपि तु सर्वत्र अस्माकं गुणग्रहणम् एव कर्तुं शक्यते चार्वाकमतेन अस्माकम् एतत् लाभाय भवति एवं जैनमतात् बौद्धमतात् प्रत्येकस्मात् किञ्चित् गुणस्य ग्रहणं करणीयम् इति तैः बहु सम्यक् प्रवर्तितमस्ति तादृशग्रन्थानामपि पर्यालोचनम् अग्रे भवेत् इति तदर्थम् अस्माकं वेब्सैट् मध्ये सः ग्रन्थः सम्पूर्णतया अस्माभिः योजितः यत्र किञ्चित् प्रोग्राम् कृतमस्ति कम्प्यूटर् द्वारा एतत् मया कम्प्यूटर् सैन्स् मध्ये अपि पाठ्यते मानवेयरस्य श्लोकवार्तिकं कम्प्यूटर् सैन्स् जनानां कृते एम् टेक् मध्ये मया पाठ्यते अपि तु तेषां श्लोकाः नोच्यन्ते अपि तु श्लोके यदस्ति तत्तु तैः सम्यक् अवगमनसौकर्याय चार्ट् रूपेण डायग्राम् रूपेण टेबल् रूपेण एवं विभिन्नप्रकारेण तस्यैव प्रतिपादनं शक्यते कर्तुम् एवं प्रायः श्रीनिवासवर्खेडि अपि किञ्चित् पुस्तकं लिखितवान् नवीनशास्त्र नवीन्यायविषये नवीन्याय रेखाचित्रणादिरूपेण कथं तस्य प्रतिपादनं शक्यते इति किञ्चित् तेनापि तद्विषये प्रयतितम् अतः अस्माभिः अद्यतनानां कृते अद्य ये तावत् विज्ञानं पठन्ति इञ्जिनियरिङ्ग् पठन्ति मेडिकल् पठन्ति तेषां कृते अपि शास्त्रे यदस्ति तत् तैर्यत् पठितं तस्मादपि उपयुक्तं तस्मादपि विशिष्टम् इति यदि अस्माभिः वक्तव्यं तर्हि मार्गस्य अनुसरणं तेषां यदिष्टं यज्ञातं तत्रैव अस्माभिरपि प्रवेशः स्यात् तेन किं भविष्यति एकस्य सम्पूर्णग्रन्थस्य प्रायः शतं प्रश्नेषु अस्माभिः तत् योजयितुं शक्यते एवं प्रश्नः भवति चेत् एवं लौकिकी उच्यते तेन समाधानं सम्यक् न भवति शास्त्रज्ञैरेवम् उच्यते तेनैव समाधानं समीचीनं भवति एवं रूपेण यदि प्रतिपादनं भवति तर्हि शास्त्राणाम् अग्रे प्रसारोपि अधिकतया भविष्यति अन्यच्च अस्माकमपि दूरे न स्थातव्यं लोके किञ्चित् भवति अस्माकं तेन किमपि नास्ति इति न चिन्तनीयम् एकः तादृशविद्वान् मया दृष्टः आसीत् पुण्यपत्तने यदा आसं तत्र केचन लक्ष्मणशास्त्रीजोषी इत्यासन् लक्ष्मणशास्त्रीजोषी इति तेषां तर्कतीर्थम् इति बिरुदः आसीत् तर्कशास्त्रे अत्यन्तं निष्णाताः आसन् अपि तु तैः प्रतिदिनं वार्तापत्रिकासु न्यूस् पेपर् मध्ये
ते तत्तद्दिनव्यावहारिकविषयेषु यद्यत् प्रचलति तत्र धर्मांशान् ते लिखन्तः आसन्। एतत् धर्मस्य विरोधी भवति, सर्वकारेण प्रकरणीयं, धर्मानुसारी एव व्यवहारः भवेत् इति तैः लिख्यमानमासीत्। बहवः तदनुसारेणापि तत्र अधिकारिणोपि ते बहु सन्तुष्टाः आसन्। एतत् मया दृष्टम्। एते न केवलं दूरे तिष्ठन्ति, अहं मम शास्त्रे स्थितोऽस्मि, भवन्तः अन्यत् किमपि जानन्ति, मम तत् सम्बन्धो नास्ति इति न वदन्ति। न्यायशास्त्रस्य प्रयोगः सामान्यलौकिकजीवनेपि भवति, तत् ते बहुवारं प्रदर्शितवन्तः। तैः एकः न्यायकोशः इत्यपि निर्मितोऽस्ति, बृहद्रूपेण बहु वाल्यूम्स् रूपेण भवति, न्यायकोशः इति लिखितः। अनन्तरं धर्मकोशः इत्यपि तैः लिखितः। तैः शास्त्रगतानां विषयाणां सामान्यलौकिकानां कृते यथा तत्र रुचिः स्यात्, यथा तत्र गौरवं स्यात्, तथा तैः कृतमासीत्। अत्रापि अस्माकं मध्ये मैसूरुनगरे कोतिमङ्गलं वरदाचार्यः इति प्रसिद्धाः आसन्, केशवदाचार्यः इति, तैरपि मया स्मर्यते। हिन्दू पत्रिकायां, हिन्दू इति आङ्ग्लभाषायां दैनन्दिनी पत्रिका आगच्छति खलु, तत्र कैश्चित् तैः कदाचित् रष्यादेशस्य विभजनं सञ्जातं। पूर्वं यु एस् एस् आर् इति आसीत्, इदानीं रष्या इति सञ्जातं। तत्र प्रायः पञ्चदशदेशरूपेण तत्र विभागः अभवत्। तत्समये तैः अर्धपृष्ठात्मकम् एकं लेखनं लिखितमासीत् केशवदाचार्यैः, न्यायशास्त्रमाधारीकृत्य तैर्लिखितं। पश्यन्तु, लोके कश्चित् धर्मं तिरस्करोति चेत् परिणामो भवति, तथा न कार्यः इति तैः लिखितमासीत्। सामान्येन न्यायशास्त्रस्य वेदान्तादिशास्त्रेषु उपकारः अस्ति, काणानं पाणिनीयञ्च सर्वकारशास्त्रोपकारकम् इत्यपि विद्यते। न केवलं शास्त्रस्य, लोकस्यापि बहु उपकारकं भवति, काणानं वा भवतु, पाणिनीयं वा भवतु। अतः तद्दृष्ट्या यदि अस्माभिः, मम एवम् इच्छा विद्यते, अस्माकं पाठशाला श्रीवेङ्कटगोपश्री श्रीरङ्गजडोविजयन्द्रमहादेशिकैः प्रारब्धा, अशीतिवर्षेभ्यः प्रचलति, एषा अभिवर्धेत। सा अभिवृद्धिश्च सामान्यैरपि श्लाघनीया स्यात्, न केवलं विद्वद्भिः, न केवलं संस्कृतज्ञैः, अपि तु सामान्यजनैरपि। यथा इदानीं द्राविडदेशे दृश्यते अस्माभिः, सनातनधर्मविषये बहु कोलाहलः, बहु विरोधः, बहु निन्दादिकं क्रियते। अपि तु अस्मिन् विषये तर्कतीर्थं लक्ष्मणशास्त्री जोषिभिः एवं केशवदाचार्यैः यत्तत्समये लिखितं, तादृशं नैयायिकैः अद्यतनैरपि एवं प्रत्युत्तरं देयं विना आग्रहम्। आग्रहं विना केवलं विषयस्तरे भवता किञ्चिदुच्यते, तस्य आधारः कः? आधारः नास्ति चेत् तर्हि तद् अभ्युपगच्छतु, नाम केवलं मम मनसि किञ्चित् आगतम् उक्तवान्, अपि तु तत् सिद्धान्तो नास्ति इति वक्तव्यं, नो चेत् वादार्थं सिद्धः स्यात्। एकं भवतु, आगच्छतु वादाय, वीतरागकथा वादः इत्यस्ति, अस्माकं कुत्रापि आग्रहो नास्ति, अपि तु तत्त्वं ज्ञातुम् इच्छामः। एवं रूपेण तत्त्वज्ञानविषये न्यायशास्त्रस्य अत्यन्तं महती भूमिका विद्यते, तस्यापि अग्रे वर्धनं यदि क्रियते तेन किं भविष्यति, क्षेत्रद्वयस्य समायोगः अपेक्षितः। आधुनिक कम्प्यूटर् सैन्स् अपि एकतः अपेक्षितं, छात्राणाम् अध्ययनमपि अपेक्षितम्, उभयोः हेतुबन्धनं कार्यं भवति। यदि कूलद्वयत्वेन एतेषां समागमेन न भवति, तर्हि लोकानाम् उपकारः न भविष्यति इति कृत्वा, यदि तादृशोपि प्रकल्पः, तादृशोपि प्रयत्नः यदि कदाचित् अग्रे भवेत्, तर्हि कलाशालायाः उन्नतेः कृते बहु उपयुक्तं भवेत् इत्यहं मन्ये। अन्यच्च विशिष्टाद्वैतिभिरेव बहु कार्यं कृतमस्ति, अद्वैतिभिर्वा द्वैतिभिर्वा तथा कृतमस्ति, तदपि अग्रे आनेतव्यं भवति। अद्य जनाः केवलं वेदान्त इत्युक्ते अद्वैतमित्येव चिन्तयन्ति, अपि तु एतैः लक्ष्मीगुरुश्रीनिवासाचार्यैः स्वग्रन्थे बहु समीचीनतया प्रदर्शितं, बहुषु सिद्धान्तेषु मध्ये अन्यतमः शाङ्करीयोपि अद्वैतः इति तैः तत्र प्रदर्शितः विद्यते। भवतु, तत्र शतं सिद्धान्ताः सन्ति, तेषु मध्ये शाङ्कराद्वैतमपि एकम्। एवं रूपेण अपि तु केवलम् एकस्यैव प्राधान्यं न भवितुमर्हति, कस्मिन् अंशे कस्य गुणः, कुत्र दोषः इति तैः सम्यक् विमर्शः कृतोऽस्ति। तादृशप्रवृत्तिर्यदि भवति, अस्माभिः
पठ्यग्रन्थात् अधिकमपि चिन्तनं करणीयं विमर्शकार्यः इति मया उच्यते। यद्यपि परीक्षादृष्ट्या किञ्चित् पठ्यते एवं रूपेण पाठ्यते तदतिरिच्यापि ततोपि अधिकं रिसर्च् रूपेण किञ्चित् अस्माभिः करणीयम्। एवं तत्र लेखनानि अस्माभिः बहुत्र प्रकाशनीयानि भवन्ति, ग्रन्थाः अपि उद्भावनीयाः कालस्य अनुगुणत्वेन प्रासङ्गिकतया। अद्यत्वे शास्त्रस्य कथं सामान्यानां प्रयोजनम् इति विषये तर्कसङ्ग्रहादपि शक्यते कर्तुं। मम सविधे प्रायः 20 प्रकाराः सन्ति तत्त्व तर्कसङ्ग्रहस्यैव प्रदर्शनम्। एकेन एवमपि कृतं, सर्वेपि दृष्टान्ताः आधुनिकाः एव दत्ताः, न कोऽपि दृष्टान्तः प्राचीनः तेन दत्तः, अपि तु आधुनिकदृष्टान्तेन सः बोधयति। अतः एवमपि शक्यते, एवं देवदत्तपाटील इति कश्चित् अस्ति गोवा मध्ये, तेन तर्कशास्त्रपाठनं क्रियते, तेनापि विभिन्नप्रकारेण किञ्चित् पुस्तकं लिखितमस्ति। सर्वे स्वस्वप्रकारेण किञ्चित् आलोच्य परामृश्य पठ्यक्रमात् अधिकमपि यदा किञ्चित् कुर्वन्ति तर्हि जनानां तस्मात् उपकारातिशयः दृश्यते, तर्हि सामान्यानामपि तत्र आकर्षणं भवितुम् अर्हति। अस्माकम् एतद् इष्यते अद्यत्वे, छात्राणां सङ्ख्या वर्धनीया, छात्राणां गुणवत्ता च वर्धनीया भवति। उत्तमाः छात्राः अधिकसङ्ख्यया सम्यक् ज्ञात्वा लोकस्य उपकाराः यदा भवेयुः तर्हि अस्य कलाशालास्थापकानां या मनीषा आसीत्, यः शुभः सङ्कल्पः आसीत्, तस्य सम्यक् फलदायित्वम् अस्माभिः द्रष्टुं शक्यम्। एतत्तु अवश्यं तत्रत्य करुणाकरस्वामिनः अनुग्रहेण एवं स्मालोरस्य अनुग्रहेण एवम् अस्मदाचार्यचरणानाम् अनुग्रहेण च अवश्यं भविष्यति, अपि तु अत्र अध्यापकानां बहु भूमिका प्रधाना वर्तते। अहं सप्रश्नयं प्रार्थये, अवश्यं पठ्यक्रमात् अधिकमपि किञ्चित् गच्छन्तु, कल्पयन्तु स्वस्थाने अन्यस्थाने अपि विभिन्नप्रकारेण अस्यैव विषयस्य यदि प्रतिपादनं कुर्वन्ति। वेदान्तदेशिकाः बहु समीचीनम् उदाहरणाः भवन्ति, न केनापि तावता ग्रन्थेषु तावता प्रकारेण विषयः विमर्शः कृतः विद्यते यथा वेदान्तदेशिके कृतो विद्यते। सर्वपूर्वाचार्यग्रन्थानामपि व्याख्यानादिकं कृतमस्ति, स्वतन्त्रग्रन्थाः लिखिताः सर्वशास्त्रेषु विभूति काव्येषु अस्ति, तद्विहाय परमसङ्गादि तेषां सर्वज्ञत्वं ज्ञाप्यते, सर्वज्ञत्वं तत्त्वकलापैः अत्रापि आसन्। अस्माकं पाठशालायामपि बहवः प्रसिद्धाः निष्णाताः आचार्याः आसन्, उपाध्यायाः आसन्, तेषामेव सदृशाः अद्यत्वेपि आधुनिकापि अध्यापकाः भवन्तु, तेषामेव मार्गे गत्वा अमुं कार्यक्रमम् इतोपि अतिशयरूपेण अधिकजनानां तत्र योजने तत्र यथा रुचिकरं स्यात् तथा कृत्वा अस्य सफलत्व इति प्रार्थ्य मम वाक्यं विरमामि। इतः परं न जाने यत्किमपि ते आगमिष्यन्ति वा पद्मवाचार्यः? नास्ति आचार्यः, कार्यबाहुल्यागच्छ। मम वाक्यम् अत्र विरमामि, यत्किमपि कञ्चित् कैश्चित् प्रष्टव्यं तदपि अग्रे तदर्थं किञ्चित् सौकर्यं कल्पयन्तु भवतां यूट्यूब् द्वारा वा बहु प्रकारेण, अपि तु तत्र चिन्ता अवश्यं भवेत्, एक्स्ट्रा करिकुलर् आक्टिविटि भवेत्, एवं रिसर्च् आक्टिविटि अवश्यं भवेत्, पब्लिकेशन् इत्यादि स्यात्। अस्माकमपि तत्र पाण्डुलिपयस्सन्ति, हरिशङ्करमहाभागानां बहूनां ग्रन्थाः मुद्रिताः सन्ति, तादृशकार्याणामपि यदि तत्रापि श्रद्धा भवति, तत्रापि कार्यशाला भवति, तर्हि बहु उपकाराय भविष्यति इति मम अभिप्रायं निवेद्य विरमामि। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। धन्यवादाः आचार्याः। श्रीमद्भिः आचार्यसार्वभौमैः यद्यदनुगृहीतं तदस्माभिः भाविकाले अवश्यं परिपाल्यते इति उक्त्वा धन्यवादसमर्पणाय संयोजकवर्यान् डाक्टर् मुकुन्दाचार्यमहाभागान् सम्पृच्छे।
निपुङ्गाचार्याः एकनिमिष तेषां कनेक्टिविटि प्राब्लम् अस्ति, अन्ये कृपया म्यूट् कुर्वन्ति इति सम्प्रार्थना ये अन्वेष्यन्ति कृपया. अस्तु, एकादशदिवसीयकार्यशालायाम् अस्यां धन्यवादसमर्पणाय मुकुन्दाचार्याः सम्प्रार्थिताः आसन्. तेषां कनेक्टिविटि प्राब्लम् अस्ति इति कारणात् दासेनैव धन्यवादवितरणं क्रियते. इयञ्च कार्यशाला अस्माकम् आचार्याणां श्रीचरणानाम् अनुग्रहेण आरब्धा. अत्र इनागरल् सेशन् मध्ये तैः श्रीचरणैः आगन्तव्यमासीत्, परं तेषां कार्यबाहुल्यात् तैः नागतम् तस्मिन् दिने. परम् अनुग्रहवचपूर्वकं ध्वनिः प्रेषिता. एवमेव तेभ्यः कलाशालापक्षतः धन्यवादकुसुमानि तेषां पाधारविन्दयोः समर्पयामः. एवमेव अस्याः कार्यशालायाः धनसाहाय्यादिकं कृत्वा अस्मान् पोषितवन्तः केन्द्रीय संस्कृतविश्वविद्यालयः, केन्द्रीयसंस्कृतविश्वविद्यालयानां कुलपतयः एवम् अधिकारिणः, तेभ्यः सर्वेभ्यः धन्यवादः वितीर्यते. एवमेव अस्माकं कलाशालायाः कार्यसचिवः धामल् पत्तङ्गि तन्मोहोदयः, तेभ्यः अपि धन्यवादः वितीर्यते. एवम् अमुं कार्यक्रमं प्रवर्तयितुं शस्त्रार्थं प्रारम्भदिनात् आरभ्य अस्माभिः सह स्थित्वा अमुं कार्यक्रमम् एतावत् समयं यावत् समीचीनतया प्रवर्तयितुं च अनुग्रहं कृतवद्भ्यः अस्माकं प्रांशुपाले महोदयेभ्यः, डाक्टर् स्वर्णगोपालकृष्णमहोदयेभ्यः धन्यवादः वितीर्यते. तान् विना इयं च कार्यशाला एतादृशसमीचीनतां न याति. एवमेव अस्माकं कार्यशालायाः देवचकवर्याः डाक्टर् मुकुन्दं महाभागाः, तेभ्यः धन्यवादः वितीर्यते. एवम् अस्माकं कलाशालायाः अध्यापकाः डाक्टर् लक्ष्मीन्द्रसिंहन् महाभागाः, डाक्टर् राजगोपालन् महाभागाः, श्रीमूलश्रीधरस्वामिनः, एवमेव डाक्टर् एस् तिरुमले महाभागाः, इतरे अध्यापकाः ये सन्ति तेभ्यः सर्वेभ्यः धन्यवादः वितीर्यते. एतावत् कालपर्यन्तम् एकादशदिवसपर्यन्तं शस्त्रार्थं बाहं गृहीतवद्भ्यः छात्रेभ्यः,
इतरासु कलाशालासु अध्यापकेभ्यः तेभ्यः सर्वेभ्यः धन्यवादं वितीर्य विरमामि। मङ्गलश्लोकेन इमां सभां समाप्तिमेष्यति कृत्वा मङ्गलाचरणं कर्तुं श्रीधराचार्याः अस्माकं कलाशालायाः अध्यापकाः सम्प्रार्थ्यन्ते। कल्याणानामविकलनिधिकापि कारुण्यधीमा नित्यामोदा निगमवचसा मौलिमन्दारमाला सम्पत्यामुदुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः। कल्याणानामविकलनिधिकापि कारुण्यधीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्यामधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः। पुनरेकवारं तत्र समापनसमारोहे अध्यक्षपदवीम् अलङ्कृतवत्यः अस्माकम् आचार्यसार्वभौमेभ्यः सौभद्रस्वामिभ्यः धन्यवादं वितीर्य एवमेव श्रीकार्यस्वामिभ्यः च धन्यवादान् वितीर्य समापयामः। अग्रिमकार्यक्रमे वयं मिलामः इत्युक्त्वा इदम् अस्याः कार्यशालायाः